गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। श्रीगुरुचरणकमलेभ्यो नमो नमः। उच्यताम्। धन शब्दस्य धिनोतेर्धनम् इति व्युत्पत्तिपक्षे तत्र यास्केन निरुक्ते धन शब्दस्य व्युत्पत्तिः उक्ता। अतः धन शब्दोऽपि व्युत्पन्नः। तर्हि तस्मिन् पक्षे तत्रापि दोषः न भवति। धन शब्द घटकानां प्रत्येकं वर्णानाम् इदानीं प्रातिपदिकसंज्ञा नैव भवितुमर्हति। अधातु अप्रत्ययः इति परिभाषा। तथा च वनादि उदाहरणं। वनस्य वनशब्दस्य तु व्युत्पत्तिः न प्रदर्शिता तत्र। भाष्यकैयटयोः इदं ध्वनितम्। अस्तु अग्रे। एतदेव उदाहरणं नाम प्रत्युदाहरणं अभ्युत्पन्न शब्दानां घटकीभूताः ये वर्णाः सन्ति तेभ्यः प्रत्येकं वर्णेभ्यः तत् तेषां प्रातिपदिकसंज्ञापत्तिः तेभ्यः स्वाद्व्युत्पत्तिः। वनमेव उक्तं, धनमिति नोक्तं। तत्र वनमित्येव उक्तमस्ति भाष्ये। तस्मात् नलोपात् व्यापत्ते दोषः। तस्मात् नलोपात् इति ज्ञातं खलु। तस्मात् नलोपात् व्यापत्तिः दोषः। अग्रे। इदम् अव्ययेभ्यः इव तेभ्योऽपि सुपः अभ्युपगमवादः अयम्। इदम् इत्युक्ते दोषदानम्। इदं दोषदानं। दोषदानं नलोपात् व्यापत्तिरूपं दोषदानम्। अव्ययेभ्यः इव तेभ्योऽपि एकवचनाभ्युपगमेन इति वर्तते। नाम यथा अव्ययेभ्यः एकवचनं भवति संख्याकर्मादीनाम् अभावेपि अव्ययेभ्यः यथा विभक्तिः भवति तद्वत् एतेषामपि संख्याकर्मादीनाम् अभावेपि एतेभ्यः अपि एकवचनं भविष्यति इति अभ्युपगम्य इदम् अभ्युपगमवादः न तु वस्तुतः सिद्धान्तः। तथा स्वीकृत्य अव्ययेभ्यः यथा भवति तथा एतेभ्यः अपि स्यात् इति अभ्युपगम्य इदं दोषदानम् अत्र प्रदत्तम्। प्रत्येकं वर्णेभ्यः सुबुत्पत्तिः स्यात्। सत्यां प्रातिपदिकसंज्ञायां प्रत्येकं वर्णेभ्यः सुबुत्पत्तिः स्यात्। एवं वन इत्यस्मिन् शब्दे वन शब्द घटकेभ्यः प्रत्येकं वर्णेभ्यः सुबुत्पत्तिः स्यात्। यदि तु एकवचनम् अभ्युपगम्य। अभ्युपगम्य नाम स्वीकृत्य। तत्र वस्तुतः प्रमाणं किमपि नास्ति। यथा अव्ययेभ्यः भवति यथा अव्ययेभ्यः एकवचनं भवति संख्याकर्मादीनाम् अभावेपि तद्वत् अत्रापि संख्याकर्मादीनाम् अभावेपि प्रत्येकं वर्णेभ्यः एकवचनं स्यात् इति अभ्युपगमवादः। यदि तु तदुत्पत्तिः सत्येव गम्यते। यदि तु इत्यस्य वस्तुतस्तु इत्यर्थः। यदि तु इति पाठान्तरमस्ति। वस्तुतस्तु इति पाठः वर्तते। अथवा अत्र यदि तु इति पाठः वर्तते क्वचित् वस्तुतस्तु इति पाठान्तरमस्ति।
यदि तु इत्यस्य वस्तुतस्तु इत्यर्थः। वस्तुतस्तु इदानीं सिद्धान्तः उच्यते। इदानीम् एतावता किं कृतम्? अर्थवद्ग्रहणस्य वनशब्दघटकेभ्यः प्रत्येकं वर्णेभ्यः तत्र प्रत्येकं वर्णानां प्रातिपदिकसंज्ञापत्तिः प्रदर्शिता, तदनन्तरं सुबुत्पत्तिः प्रदर्शिता। एतत् सर्वम् अव्ययेभ्यः इव अत्रापि सोः उत्पत्तिम् अभ्युपगम्य दूषणदानं कृतम्। किन्तु वस्तुतस्तु इत्यनेन सिद्धान्तः उच्यते। वस्तुतस्तु यदि तु तदुत्पत्तिः सत्येव गमके, तदुत्पत्तिः नाम सुबुत्पत्तिः सत्येव गमके, संख्याकर्मादीनाम् अभावेपि सोः उत्पत्तिः कुत्र भवति? यत्र गमकं किञ्चित् वर्तते। गमकं नाम प्रमाणम्। यदि संख्याकर्मादिदयः न सन्ति तथापि यदि प्रमाणं वर्तते तदा एव सुबुत्पत्तिः भवति। यदि प्रमाणं नास्ति चेत् तदा सुबुत्पत्तिरपि न भवति। इत्यपि एकवचनम् उत्सर्गतः करिष्यते इत्यपि कुत्र प्रवर्तते? यत्र गमकं वर्तते तत्रैव प्रवर्तते। एकवचनं गमके सत्येव, प्रमाणे सत्येव प्रवर्तते। प्रमाणाभावे एकवचनम् उत्सर्गतः करिष्यते इत्यस्यापि प्रवृत्तिः न भवति। प्रातिपदिकसंज्ञापत्तिः अस्तु नाम, तथापि सुबुत्पत्तिः वक्तुं न शक्यते। अतः फलाभावादेव प्रातिपदिकसंज्ञा न भविष्यति। फलाभावादेव वनादिघटकानां प्रत्येकं वर्णानां प्रातिपदिकसंज्ञा न भविष्यति। यतोहि प्रातिपदिकसंज्ञायां सत्यामपि तेभ्यः सुबुत्पत्तिः वक्तुं न शक्यते। यथा अव्ययेभ्यः संख्याकर्मादीनाम् अभावेपि सुबुत्पत्तिः भवति, तथा वनादिशब्दघटकेभ्यः प्रत्येकं वर्णेभ्यः संख्याकर्मादीनाम् अभावेपि सुबुत्पत्तिः भवितुं नार्हति। कुतः? अव्ययेभ्यः सुबुत्पत्तौ अस्ति गमकं, किन्तु वनादिशब्दघटकेभ्यः प्रत्येकं वर्णेभ्यः सुबुत्पत्तौ गमकं किमपि नास्ति, प्रमाणं किमपि नास्ति। यथा अव्ययेभ्यः उत्पत्तौ अव्ययादाप्सुपः इति गमकम् इति सूत्रमेव गमकं प्रमाणम्। अव्ययादाप्सुपः अनेन किं क्रियते? अव्ययात् उत्पन्नस्य सुपः लुक् क्रियते। अव्ययात् उत्पन्नस्य सुपः लुक् क्रियते। यदि सुबुत्पत्तिरेव न भवेत् तर्हि सुप लुक् विधानं व्यर्थं स्यात्। तस्मात् अव्ययादाप्सुपः इति सूत्रप्रामाण्यात् इति शास्त्रप्रामाण्येन अव्ययेभ्यः अस्ति सुबुत्पत्तिः भवति। संख्याकर्मादीनाम् अभावेपि सुबुत्पत्तिः भवत्येव, किन्तु वनादिघटकेभ्यः प्रत्येकं वर्णेभ्यः तु सुबुत्पत्तौ किमपि तादृशं प्रमाणं नास्ति। अतः तेभ्यः सुबुत्पत्तिः आपादयितुं न शक्यते। तथा च तत्र दोषः एव नास्ति। सुबुत्पत्तिः भवति चेत् तदानीं पदत्वम् अनन्तरं नलोपाद्यापत्तिः वक्तुं शक्यते, किन्तु इदानीं सुबुत्पत्तिरेव न भवितुमर्हति प्रमाणाभावात्। प्रमाणाभावात् न भवितुमर्हति। अतः नलोपाद्यापत्तिरूपः दोषः नास्ति तत्र। तस्मात् तत् प्रत्युदाहरणं भवितुं नार्हति। अव्ययादाप्सुपः इति गमकं नान्यत्र एकवचनम् इति महासंज्ञाकरणात्। न अन्यत्र, अन्यत्र न भवति। यत्र गमकं नास्ति तत्र सुबुत्पत्तिः न भवति। किमर्थम्? एकवचनमिति महासंज्ञाकरणात्। एकवचनमिति महासंज्ञा क्रियते। महासंज्ञा क्रियते, एकत्वम् उच्यते अनेन इति एकवचनम्। एकत्वम् उच्यते अनेन इति एकवचनम्। तर्हि महासंज्ञाकरणम् अन्वर्थत्वाय भवति। तर्हि यदि प्रमाणं विनापि संख्यादीनाम् अभावे एकवचनसंज्ञकः प्रत्ययः स्यात् तर्हि एकवचनमिति महासंज्ञाकरणमेव अनर्थकं स्यात्। यत्र तु एकत्वम् उच्यते, यत्र तु एकत्वस्य प्रतीतिः अस्ति,
तत्र तु एकवचनं भविष्यत्येव। यत्र एकत्वस्य संख्यायाः अन्वययोग्यता वर्तते तत्र द्विबहुत्वयोः अभावे द्वित्वबहुत्वयोः अविवक्षायाम् एकत्वस्य विवक्षा अस्माभिः कर्तुं शक्यते। यदि एकत्वान्वय योग्यता अस्ति चेत् तर्हि तस्मिन् स्थले एकवचनं तु भवत्येव, किन्तु यत्र संख्यान्वय योग्यता नास्ति तत्रापि एकवचनसंज्ञकः प्रत्ययः कर्तव्यश्चेत् तर्हि सति गमके एव तत्र एकवचनसंज्ञकः प्रत्ययः कर्तुं शक्यते। अन्यथा गमकाभावेपि यदि एकवचनसंज्ञकः प्रत्ययः तत्रापि क्रियेत तथा सति एकवचनमिति महासंज्ञाकरणम् अनर्थकं स्यात्। अवगतं वा? एकवचनमिति योगः यः वर्तते तत्र यद्यपि उद्देश्यदले कस्यापि प्रवेशो नास्ति, अस्य विवक्षायाम् एकवचनं भवति इत्यादिकं नास्ति। यथा द्विवचनं द्वित्वविवक्षायां भवति, बहुवचनं बहुत्वविवक्षायां भवति, तथा एकवचनं कस्य विवक्षायां भवति इति नास्ति। एकवचनं भवति यत्र द्वित्वस्य बहुत्वस्य च विवक्षा नास्ति तत्र एकवचनं भवति। तत् द्विबहवो द्विवचनैकवचने द्विवचन बहुवचने इति न्यासः कृतः। एकवचनमिति पृथक् सूत्रं तथा भगवता भाष्यकृता उक्तं। तत्र एकत्वे एकवचनमिति सूत्रं नास्ति, केवलम् एकवचनम् इत्येव वर्तते। द्विवचन बहुवचने अपवादौ भविष्यतः। द्विवचनम् एवं बहुवचनं बाधकं भवति। कस्य? कुत्र यत्र द्वित्वस्य विवक्षा अस्ति बहुत्वस्य विवक्षा अस्ति तत्र। यत्र द्वित्वस्य विवक्षा नास्ति बहुत्वस्य विवक्षा नास्ति तत्र तु किं भवति? यदि एकत्वान्वय योग्यता अस्ति तर्हि एकवचनं भवति। कुत्रचित् एकत्वान्वय योग्यतायाः अभावेपि सति गमके एकवचनसंज्ञकः भवति, प्रत्ययः भवति। सर्वत्र यत्र संख्यान्वय योग्यतैव नास्ति तत्र सर्वत्रापि एकवचनसंज्ञकः प्रत्ययः भवति इति उच्यते चेत् एकवचनमिति महासंज्ञाकरणम् अनर्थकं स्यात्। उच्यताम्। प्रकृते तु न तथा गमकम्। अत एव ज्ञाप्रातिपदिकादिकसूत्रे प्रातिपदिकाधिकार अभावे तिङन्तेभ्यः तदुत्पत्तिम् आशङ्क्य एकत्वादीनाम् उक्तत्वात् न इति समाहितं भाष्ये। प्रकृते तु न तथा गमकम्। प्रकृते तथा किमपि प्रमाणं नास्ति। अत एव सति गमके एव एकवचनसंज्ञकप्रत्ययस्य उत्पत्ति स्वीकारात् ज्ञाप्रातिपदिकात् इति सूत्रे भाष्ये तिङन्तेभ्यः तदुत्पत्तिम् आशङ्क्य एकत्वादीनाम् उक्तत्वात् उक्तार्थानाम् अप्रयोगः इति न्यायेन तत्र एकवचनसंज्ञकः प्रत्ययः नाम इदानीं किमस्ति? ज्ञाप्रातिपदिकादिति सूत्रमस्ति। तत्र प्रातिपदिकाधिकारः यदि नास्ति चेत् तर्हि स्वादयः प्रत्ययाः तिङन्तेभ्यः अपि स्युः इति आपत्तिः। तर्हि तिङन्तेभ्यः स्युश्चेत् तर्हि इदानीं गच्छति अथवा पठति पठता पठन्ति एते तिङन्ताः शब्दाः, एतेभ्यः इदानीं स्वादिप्रत्ययाः वक्तव्याः। तर्हि कः प्रत्ययः वक्तव्यः? पठति इति उच्यते तत्र संख्या एकत्व संख्या तु तिप्रत्ययेन उक्तैव। एवं पठता इत्यत्र द्वित्वसंख्या उक्ता, एवं पठन्ति इत्यत्र बहुत्वसंख्या उक्ता अस्ति। तर्हि उक्तार्थानाम् अप्रयोगः इति न्यायेन एकवचनसंज्ञकः द्विवचनसंज्ञकः बहुवचनसंज्ञकाश्च प्रत्ययाः भवितुं नार्हन्ति। उक्तार्थानाम् अप्रयोगात् उक्तस्य अर्थस्य पुनः प्रयोगः न भवति। इत्युक्ते
यदि एकेन शब्देन कश्चन अर्थः उक्तः तर्हि तस्मिन्नेव अर्थे अपरस्य प्रयोगः न भवति। अपरस्य प्रयोगः न भवति। तर्हि उक्तत्वात् संख्याया उक्तत्वात् तत्र प्रत्ययः स्वाद्युत्पत्तिः भवितुं नार्हन्ति भवितुं नार्हति इति उक्तम्। यदि एकवचन संज्ञकः प्रत्ययः उत्सर्गतः सर्वत्र भवेत् तर्हि तत्रापि एकवचन संज्ञकस्य प्रत्ययस्य उत्पत्ति स्यात् इति आपादयितुं शक्यते स्म। तत्रापि एकवचनम् उत्सर्गतः करिष्यते, एकवचन संज्ञक प्रत्ययस्य उत्पत्तिः आपादयितुं शक्यते स्म, किन्तु तथा न कृतम्। तथा एकवचन संज्ञकस्य प्रत्ययस्य उत्पत्तिः न आपादिता तत्र भाष्यकृता। कुतः नापादिता? गमकं नास्ति, किञ्च एकवचनमिति महासंज्ञा वर्तते। महासंज्ञाकरणम् अन्वर्थत्वाय भवति। एकत्वं तु उक्तमेव तत्र तिङन्तेन, तर्हि तदेव एकत्वं वक्तुं पुनः एकवचनसंज्ञकः प्रत्ययः तत्र न भवितुम् अर्हति उक्तार्थानाम् अप्रयोगात्। प्रातिपदिकाधिकाराभावे प्रातिपदिकाधिकारः यदा नास्ति तदानीं तिङन्तेभ्यः अपि प्रातिपदिकादि ज्ञां प्रातिपदिकादिति सूत्रे प्रातिपदिकादित्यस्य अभावे केवलं ज्ञाप् अस्ति, प्रातिपदिकादिति नास्ति, तर्हि तिङन्तेभ्यः अपि तत्र विभक्त्युत्पत्तिः आशंकिता, किन्तु तत्र संख्यादीनाम् उक्तत्वात् तत्र न भविष्यन्ति, स्वादयः न भविष्यन्ति इति उक्तम्। यदि गमकाभावेपि प्रमाणाभावेपि एकवचनसंज्ञकः प्रत्ययः स्यात् तर्हि तत्रापि आपादयितुं शक्यते। एकवचनसंज्ञकः प्रत्ययः स्यात् इति वक्तुं शक्यते खलु। तथा तु नोक्तं। तेन किं ज्ञायते? यत्र गमकमस्ति प्रमाणमस्ति तत्रैव एकवचनसंज्ञकः प्रत्ययः भवति। त्वद्रीत्या गमकाभावेपि प्रमाणाभावेपि सर्वत्र एकवचनसंज्ञकः प्रत्ययः भवति इति उच्यते चेत् तर्हि अत्रापि एकवचनसंज्ञकः प्रत्ययः स्यात् इति आपादयितुं शक्यते भाष्यकारैः, किन्तु तथा तु भाष्यकारैः न उक्तम्। अवगतम्? अत एव अग्रे भाष्ये अर्थवत्पदस्य दशदाडिमानि इत्यादि पदसमुदायः निरर्थकः व्यावर्त्यत्वेन प्रदर्शितः। अत एव इत्युक्ते संख्याकर्मादीनां भावे नाम सति गमके एव एकवचनसंज्ञक प्रत्ययस्य उत्पत्ति स्वीकारादेव प्रमाणाभावे एकवचन संज्ञक प्रत्ययस्य उत्पत्तिः न भवति इति स्वीकारादेव धनं वनम् इत्यादि प्रत्युदाहरणम् उक्त्वा अनन्तरम् अन्ते अग्रे दश दाडिमानि षड् अपूपाः इति पदसमुदायः। कीदृशः पदसमुदायः? षड् अपूपाः। अयं पदसमुदायः निरर्थकः। अस्य पदसमुदायस्य कोऽपि अर्थः नास्ति। प्रत्येकं पदस्य अर्थः वर्तते, किन्तु अस्य पदसमुदायस्य कोऽपि अर्थः नास्ति। नास्ति। तत्र दश इति पृथक् अस्ति, दाडिमानि इति पृथक् अस्ति। प्रत्येकम् अन्वयाभिप्रायेण इमानि पदानि न प्रयुक्तानि सन्ति, पृथक् पृथक् वर्तते। तर्हि दश इति पृथक् अस्ति, दाडिमानि इति पृथक् अस्ति, षड् इति पृथक् अस्ति, अपूपाः इति पृथक् अस्ति। प्रत्येकं पदानाम् अर्थवत्वेपि एतेषां पदानां यः समुदायः दश दाडिमानि षड् अपूपाः इति समुदायः यः वर्तते सः समुदायः निरर्थकः अस्ति। अतः इदानीम् अर्थवदित्यस्य अभावे
अस्य समुदायस्य धातुभिन्नत्वात् प्रत्ययभिन्नत्वात् प्रत्ययान्त तदादि भिन्नत्वात् च प्रातिपदिक संज्ञा स्यात्। सत्याञ्च प्रातिपदिक संज्ञायां विभक्तीनां लुक् स्यात्। एतत् समुदाय घटकाः याः विभक्तयः सन्ति तासां विभक्तीनां प्रातिपदिकावयवत्वेन सुपो धातु प्रातिपदिकयोः इति सूत्रेण लुगापत्ति स्यात्। संज्ञा वर्तते तत्र दाडिमानि इति वर्तते खलु। दाडिमानि इत्यत्र प्रत्ययः सु विभक्तिः वर्तते। कः अस्ति? जस्। जस् वर्तते। इदानीं तस्य लुक् स्यात्। प्रातिपदिकावयवत्वं तस्य वर्तते। अपूपाः इत्यत्र तस्यापि लुक् स्यात्। अयं दोषः स्यात्। एतेषां तत्र विभक्ति एतासां विभक्तीनां लुक् स्यात्। प्रातिपदिकावयवत्वेन सुपो धातु प्रातिपदिकयोः इत्यनेन लुगापत्तिः दोषः अस्ति। अयं व्यावर्त्यत्वेन अयं समुदायः व्यावर्त्यत्वेन प्रदर्शितः। यदि प्रातिपदिक अर्थवदिति सूत्रे अर्थवदिति नास्ति चेत् तर्हि अस्य समुदायस्य प्रातिपदिकत्वापत्तिः उक्ता। व्यावर्त्यत्वेन अर्थवत् पदस्य व्यावर्त्यत्वेन इत्यर्थः। अर्थवत् पदाभावे अस्य समुदायस्य प्रातिपदिक संज्ञापत्ति स्यात् इति अतः अर्थवदिति देयम्। अर्थवदिति उच्यते चेत् अयं समुदायः न अर्थवान् किन्तु निरर्थकः अयं समुदायः अस्ति। अतः अस्य समुदायस्य प्रातिपदिक संज्ञा न भवति। उच्यताम् अग्रे। वदतु। तत्र हि सुपो धातु इत्यस्य प्राप्तिरिति तदेवास्य मुख्यं व्यावर्त्यम्। तत्र हि यदि अस्य प्रातिपदिक संज्ञा स्यात् तर्हि सुपो धातु प्रातिपदिकयोः इत्यनेन विभक्तीनां लुक् स्यात्। अतः इदमेव अस्य मुख्यं व्यावर्त्यम् अर्थवत् पदस्य। अग्रे। वचतः कल्पम् इत्यादौ तत्त्ववित्तौ सूत्रे अपि सूत्रस्थं भाष्यं गमकम्। तर्हि तत्र उच्यते कैश्चित् शङ्का क्रियते भवद्भिः संज्ञाकर्मादीनाम् अभावे सति गमके एव एकवचनसंज्ञकः प्रत्ययः भवति इति उक्तं। तर्हि पचतः कल्पम् इत्यत्र किमपि प्रमाणं नास्ति। पचतः कल्पम् इति प्रयोगः अस्ति। तत्र ईषदसमाप्तौ कल्पप्देश्य देशीयरः इति सूत्रे तिङश्च इति वार्तिकमस्ति। तेन तिङन्तात् ईषदसमाप्त्यर्थे कल्पप् देश्य देशीयरः एते प्रत्ययाः भवन्ति। तर्हि इदानीम् इदं तिङन्तमस्ति पचतः इति। अस्मात् तिङन्तात् ईषद् असमाप्तौ ईषदसमाप्तौ किंचित् न्यूनौ पचतः इत्यर्थे किंचित् न्यूनौ पचतः इत्यर्थे कल्प प्रत्ययः। पचतः इति तिङन्तात् कल्प प्रत्ययः। इदानीं कल्प प्रत्ययः क्रियते तर्हि पचतः कल्प इति जातं। कल्पम् इत्यत्र पकारस्य संज्ञा अनन्तरं लोपः। पचतः कल्प इति जातम्। इदानीं भाष्यकारैः तत्र अम् प्रत्ययः अम् इति वर्तते। इदानीं पचतः कल्पम् इति वर्तते खलु। तत्र अमः अभावः आशंकितः। अम् न स्यात् इति उक्तम्। किञ्च अग्रे उक्तम् अत्र तिङन्तेन क्रिया अभिधीयते। क्रिया च एका न द्वित्वादिमती। तथा च अत्र क्रिया यदि एका अस्ति चेत् तर्हि पचतः इत्यत्र द्विवचनं कथम् इति आशंकितम्। पचतः इत्यत्र द्विवचनं कथं? क्रिया तु एका भवति न द्वित्वादिमती तिङन्तात् भेदानवगतेः।
क्रियाचैका न द्वित्वादिमती तिङन्तात् भेदानवगते इति उक्त्वा तत्र द्विवचनादीनां प्रत्ययानाम् अनुत्पत्तिम् आशंक्य तत्र उत्पत्तिः भवितुं नार्हति तर्हि आशंकां कृत्वा साधनापेक्षत्वेन नाम कर्त्रादि साधनापेक्षत्वेन द्विवचनादि प्रत्ययानाम् उपपत्तिः कृता नाम पचतः इत्यत्र द्विवचनं भवति पचन्ति इत्यत्र बहुवचनं किम् अपेक्षया भवति कर्तृगत द्वित्व विवक्षायां न तु क्रियागतं द्वित्वं तत्र विवक्ष्यते कर्तृगत द्वित्व विवक्षायां द्विवचनं भवति एवं कर्तृगत बहुत्व विवक्षायां बहुवचनं भवति पचन्ति कल्पम् तत्र साधनापेक्षत्वेन द्विवचनात् व्युत्पत्तिम् उपपाद्य अनन्तरं कल्पबन्तात् पचतः कल्प इत्यस्मात् एकवचनोत्पत्तिः तत्र एकवचनम् उत्सर्गतः करिष्यते इति न्यायम् आश्रित्य एकवचनम् उत्सर्गतः करिष्यते इति आश्रित्य तत्र एकवचनस्य उत्पत्तिः भाष्यकारैः कृता अस्ति तर्हि तदेव प्रमाणमस्ति भाष्यमेव प्रमाणम् अस्माभिः कर्तुं न शक्यते भाष्यकारैः उच्यते कुत्र अत्र एकवचनं भवति चेत् तदस्माकं प्रमाणं भवति भाष्यकारैः तत्र एकवचनोत्पत्तिः कृता अस्ति पचतः कल्पम् इत्यत्र एकवचनम् उत्सर्गतः करिष्यते तर्हि तदेव अस्माकं प्रमाणं भवति अतः तत्रापि कल्पवाद्यन्तात् एकवचनोत्पत्तौ भाष्यं गमकम् अस्ति पचतः कल्पम् इत्यत्र एकवचनोत्पत्तिः वर्तते तर्हि एकवचनोत्पत्तौ किं गमकं तर्हि भाष्यं गमकम् अस्ति अवगतं वा नावगतम् इदानीं किमस्ति पचतः कल्पम् इत्यत्र पचतः कल्पम् इत्यस्य ईशं न्यूनौ पचतः ईशदसमाप्तौ कल्पदेश्य देशीयरः इति सूत्रेण इति सूत्रस्थेन तिङश्च इति वार्तिकेन तिङन्तात् कल्पप्रत्ययः विधीयते ईशदसमाप्त्यर्थे तर्हि कः अभिप्रायः ईशं न्यूनौ पचतः कल्पम् इति प्रयोगः अस्ति इदानीं प्रश्नः अस्ति अत्र पचतः इत्यत्र पूर्वं द्विवचनं वर्तते द्विवचनं श्रूयते तत् कथम् इति आशंका कृता कुतः आशंका जायते यतोहि पच धातुः वर्तते पच धातुना क्रिया उच्यते पाकक्रिया उच्यते क्रिया तु एका एव भवति एका क्रिया तत्र भेदस्य प्रतीतिः नास्ति एका एव क्रिया तिङन्तात् पचतः इत्यस्मात् भेदस्य प्रतीतिः न भवति तर्हि कथं द्वित्वादिमती क्रिया न भवति तर्हि द्विवचनं कथं स्यात् पचतः इत्यत्र इति आशंकां कृत्वा साधनगतं द्वित्वम् आदाय साधनं नाम कारकं क्रियायाः यत् कारकं कर्तृरूपम् अत्र कर्तृरूपं यत् साधनं तद्गत द्वित्वाभिप्रायेण तत्र द्विवचनसंज्ञकः प्रत्ययः उपपादितः एवं च पचतः इत्यत्र द्विवचनसंज्ञकः प्रत्ययः साधनगत द्वित्वाभिप्रायेण भवति इति जातम् इदानीं कल्प इति प्रत्ययः कृतः तस्मात् तर्हि इदानीं पचतः कल्प इति यद्वर्तते कल्पान्त तदादि शब्दः यः अस्ति कल्पवन्त तदादि कल्प कर्म नास्ति भो कल्प प्रत्ययः अस्ति कल्पविधि प्रत्ययः अस्ति कर्म नास्ति कल्पविधि प्रत्ययः तर्हि पचतः कल्प इति जातम् इदानीम् अस्मात् शब्दात् कल्पवन्त तदादि यः शब्दः पचतः कल्प इति शब्दः तस्मात् इदानीम् एकवचनं स्वीकृतम्
एकवचनस्य उत्पत्तिः तत्र भाष्यकारैः स्वीकृता। हा? तत्र एकत्वं यद्यपि अत्र किमस्ति संख्यान्वय एकत्वान्वय एकत्वं क्रियागतम् एकं स्वाभाविकम् एकत्वम् अस्ति, क्रियागतं स्वाभाविकम् एकत्वम् अस्ति, तत् उक्तं च वर्तते, क्रियागतम् एकत्वम् उक्तमपि वर्तते, तस्य एकत्वस्य उक्तत्वेपि क्रिया नाम क्रिया द्वित्वादिमती न भवति, क्रिया एका एव क्रिया भवति। द्विवचन संज्ञकः यः प्रत्ययः स तु साधनगत द्वित्वाभिप्रायेण तत्र कृतः। इदानीं क्रियागतैकत्वाभिप्रायेण एकवचन संज्ञकः प्रत्ययः अत्र कल्पबन्ततदादेः तत्र कृतः अस्ति। इदानीं क्रियागतैकत्वाभिप्रायेण किमर्थम् एकवचन संज्ञकः प्रत्ययः कृतः? तत् एकत्वम् उक्तमेव वर्तते, एकत्वं पूर्वं श्रूयताम्, क्रियागतैकत्वाभिप्रायेण एकवचन संज्ञकः प्रत्ययः कृतः। तत्र शङ्का भवति, क्रियागतं यद् एकत्वं तत्तु उक्तमेव अस्ति, उक्तमेव अस्ति चेत् उक्तार्थानाम् अप्रयोगः इति न्यायात् एकवचन संज्ञकस्य प्रत्ययस्य पुनः अत्र कथं प्राप्तिः इति चेत् अत्र एकवचन संज्ञकः प्रत्ययः अनुवादकः भविष्यति, केवलम् अनुवादकः अस्ति। क्रियागतं यत् एकत्वं तस्य अनुवादं करोति केवलम्। एवञ्च प्रकृते अभिप्रायः कः अस्ति इत्युक्ते पचतः कल्पम् इत्यत्र भाष्यकारैः एकवचनम् उत्सर्गतः करिष्यते इति उक्त्वा अनुवादकैकवचन संज्ञक प्रत्ययस्य उत्पत्ति स्वीकृता वर्तते। तर्हि इदं भाष्यम् अत्र प्रत्ययोत्पत्तौ गमकं वर्तते, प्रमाणं वर्तते। तस्मात् पचतः कल्पम् इत्यत्र एकत्वस्य उक्तत्वेपि तत्र भाष्यवचन प्रामाण्यात् तत्र एकवचन संज्ञकः प्रत्ययः स्वीक्रियते। तेन किम् आयातं? यत्र प्रमाणमस्ति तत्र एकत्वस्य उक्तत्वेपि इदानीम् एकशब्दात् एकवचन संज्ञकः प्रत्ययः भवति न वा? द्विशब्दात् द्विवचन संज्ञकः प्रत्ययः भवति न वा? कथं भवति? एकत्वं तु उक्तमेव प्रकृत्या, द्वित्वं तु प्रकृत्या उक्तमेव, तर्हि उक्तार्थानाम् अप्रयोगः इति न्यायेन तत्र न स्यात् खलु। पदसंस्कारार्थम् इति न, तत्र वचनग्रहणं वर्तते। वचन प्रातिपदिकार्थ लिंग परिमाण वचनमात्रे प्रथमा इत्यत्र सूत्रे वचनग्रहणात् उक्तार्थानाम् अप्रयोगः इति न्यायस्य बाधो भवति। तथा च किञ्चित् एवं पीत्वा न पाठयामि। तर्हि बाधा भवति, उक्तार्थानाम् अप्रयोगः इति न्यायस्य बाधा भवति। अतः तत्र एक अनुवादक विभक्तिः, अनन्वितार्थ विभक्ति कल्पनापेक्षया अनुवादक विभक्ति कल्पना न्याय्या इति अस्ति। तर्हि तत्र विभक्तयः एकादिशब्दात् याः उत्पद्यन्ते ताः विभक्तयः अनुवादिकाः विभक्तयः भवन्ति। तद्वदत्रापि वर्तते, अनुवादिका विभक्तिः भवति अत्रापि पचतः कल्पम् इत्यत्रापि। तर्हि अत्र पचतः कल्पम् इत्यत्र एकवचनस्य उत्पत्तौ भाष्यं प्रमाणमस्ति। अतः तत्र प्रमाणाभावेपि एकवचनस्य उत्पत्तिः न वक्तुं शक्यते, अस्ति तत्र प्रमाणं। किन्तु निरर्थकवर्णेभ्यः वनादिशब्दघटकेभ्यः एकवचनस्य उत्पत्तौ किमपि प्रमाणं नास्ति। अतः अत्र वक्तुं न शक्यते प्रमाणाभावः। समास ग्रहण कृत नियमस्तु अर्थवत् समुदाय विषयक इति भाष्ये स्पष्टम् इति तेन अस्य व्यावृतिः इति तत्र पुनः एका शंका जायते।
समासग्रहण इदानीं दश दाडिमानि षड् अपूपाः इति निरर्थकस्य समुदायस्य प्रातिपदिकसंज्ञापत्तिः उक्ता। तत्र शंका भवति कृत्तद्धितसमासाश्च इति सूत्रे समासग्रहणं नियमार्थं वर्तते। तर्हि नियमार्थं वर्तते चेत् कीदृशः नियमाकारः तत्र भवति? यत्र संघाते पूर्वभागपदं तस्य चेत् भवति तर्हि तेन वाक्यस्य न वाक्यस्य व्यावृत्तिः क्रियते। तर्हि अयं संघातः अस्ति। दश दाडिमानि षड् अपूपाः इति संघातः। अस्मिन् संघाते पूर्वो भागः पदमस्त्येव। दश इति पदमस्ति, दाडिमानि सर्वाणि पदान्येव। तर्हि यस्मिन् संघाते पूर्वो भागः पदं तस्य भवति चेत् समासस्यैव भवति। तर्हि अत्र समासस्तु नास्ति। तर्हि अस्य व्यावृत्तिः भविष्यति समासग्रहणकृतनियमेन। दश दाडिमानि षड् अपूपाः इत्यस्य प्रातिपदिकसंज्ञायाः व्यावृत्तिः भविष्यति। तर्हि अर्थवत् ग्रहणाभावे अत्र अस्य समुदायस्य प्रातिपदिकसंज्ञापत्तिः नास्ति। समासग्रहणकृतनियमेन अस्य व्यावृत्तेः इति शंका जायते। तदानीं किमुच्यते? न, तथा नास्ति। कृत्तद्धितसमासाश्च इत्यत्रापि अर्थवदिति अनुवर्तते। तर्हि अर्थवान् यः समासः, नाम तत्रापि अर्थवान् यः समुदायः, तत्र समासग्रहणेन कीदृशः नियमः क्रियते? यस्मिन् अर्थवति समुदाये पूर्वः भागः पदं तस्य चेत् भवति तर्हि समासस्यैव। एतादृशः नियमः क्रियते। नाम अर्थवत् समुदाय विषयकः सः नियमः भवति, न तु निरर्थक समुदाय विषयकः नियमः। तेन अस्य व्यावृत्तिः वक्तुं न शक्यते, यतोहि अयं समुदायः अर्थवान् समुदायः नास्ति। यस्मिन् अर्थवति समुदाये पूर्वः भागः पदं तस्य समुदायस्य भवति चेत् तर्हि समासस्यैव इति नियमाकारः वर्तते। अवगतं वा? तर्हि प्रकृते अर्थवान् समुदायः अयं नास्ति। अतः अस्य समुदायस्य नियमेन व्यावृत्तिः वक्तुं न शक्यते। अस्मात् अस्य प्रातिपदिकसंज्ञापत्तिस्तदवस्था। अतः अर्थवद्ग्रहणं कर्तव्यम्। नियमस्य आकारः कः? यत्र संघाते, यत्र समुदाये, कीदृशे समुदाये? अर्थवति समुदाये। यस्मिन् अर्थवति समुदाये पूर्वः भागः पदं तस्य समुदायस्य प्रातिपदिकसंज्ञा भवति चेत् तर्हि समासस्यैव इति नियमः। तर्हि अयं समुदायः न अर्थवान्। दश दाडिमानि षड् अपूपाः इति समुदायः अर्थवान् अस्ति वा? दश इत्यस्य न, समुदायस्य अर्थः अस्ति वा? समुदायः न अर्थवान्। दश इत्यस्य अर्थः भवतु नाम, दाडिमानि इत्यस्य अर्थः भवतु नाम, किन्तु अस्य समुदायस्य कः अर्थः? विशिष्टः कोऽपि अर्थः नास्ति। अतः निरर्थकः अयं समुदायः। निरर्थकः अयं समुदायः। किमपि उच्यते, हस्ती, अश्वः, गर्दभः, गौः, अयं समुदायः। अस्य कः अर्थः अस्ति? समुदायस्य कोऽपि अर्थः नास्ति। तर्हि एतादृशः समुदायः निरर्थकसमुदायः इति। समासग्रहणकृतनियमेन तु नियमस्तु अर्थवत् समुदाय विषयकः अस्ति। समासग्रहणकृतनियमस्तु साजात्यात् नियमस्य सजातीयापेक्षत्वेन अर्थवत् समुदाय विषयकः एव नियमः भवति तत्र। एवञ्च प्रकृते तु समुदायः निरर्थकः अस्ति उच्यताम्। तदपि तस्यापि न, तस्यापि यदि इदानीं दशत्वसंख्यायाः दाडिम पदार्थे
अन्वयापेक्षया यदि दश दाडिमानि अन्वय अन्वय तथा उच्यते चेत् तु सार्थकः समुदायः। हाँ, किन्तु अत्र तथा अभिप्रायः नास्ति। दश इति पदेन या संख्या उपस्थाप्यते तस्याः संख्यायाः दाडिमपदार्थे अन्वयाकांक्षया इदं न प्रयुक्तं। दश दाडिमानि, दश इति किञ्चित् पृथक् अस्ति, दाडिमानि इति किञ्चित् पृथक् अस्ति, परस्परम् आकांक्षा नास्ति। अत्र निराकांक्षत्वादेव अस्य समुदायस्य नैरर्थक्यं, परस्परम् अन्वयाकांक्षा अत्र नास्ति, अतः निरर्थकः अयं समुदायः। तादृशः समुदायः यदि अस्ति आकांक्षा चेत् दश दाडिमानि इति तु सम्यक् एव अस्ति, सार्थकः एव भवति, किन्तु तथा आकांक्षा अत्र नास्ति, विवक्षा तथा नास्ति। प्रयोक्तुः तथा विवक्षा अत्र नास्ति। यदा अत्र किमस्ति, अत्र दश इति छात्राः उपविष्टाः, तर्हि दश, अत्र पञ्च दाडिमानि सन्ति, तर्हि दश दाडिमानि, तत्र किमपि षट् वर्तन्ते, षट्, तत्र किमपि अपूपाः वर्तन्ते, तर्हि अपूपाः इति किमपि उच्यते। तत्र परस्परम् अन्वयाकांक्षा नास्ति, तत्र विवक्षा नास्ति तथा। उच्यताम् अग्रे। यद्यपि अर्थवत्वम् इति अधातुरिति पर्युदासात् यद्यपि अर्थवत्वं लभ्यते तथापि उत्तरार्थं तत् इति उक्तं मूले। व्याख्यानात् अर्थवत्वेनैव सादृश्यं गृह्यते। व्याख्यानात् इति जातम् अस्माभिः बहु तत्र बहु लक्ष्य संस्कार मूलकात् व्याख्यानात् अर्थवत्वेनैव सादृश्यं गृह्यते, न तु अन्येन केनचित् धर्मेण। अर्थवत्वेनैव सादृश्यं गृह्यते, अतः अधातुरिति पर्युदासेन अर्थवत्वस्य लाभः भविष्यति। तर्हि किमर्थम् अर्थवत् ग्रहणम् इति चेत् उत्तरार्थं तत्, उत्तरार्थम् उत्तरसूत्रे अनुवृत्त्यर्थम् अर्थवत् ग्रहणम् अत्र कृतम्। अग्रे अपि उच्यताम् एकम्। उक्तमिति उक्तन्, किमस्ति मूले? उत्तरार्थं तत्, अग्रे एतच्च सुप्तिगन्तं पदमिति भाष्ये ध्वनितम् इति अस्ति। उत्तरार्थं तद् इति उक्तम् इति अस्ति खलु मूलं, तथापि उत्तरार्थं तद् इति उक्तम्। अत्र उक्तम् इति प्रतीकमादाय शब्दरत्नकारैः उच्यते। किमुच्यते? एतेन इदम् उक्तमेव पुनर्दार्ढ्याय उच्यते इति सूचितम्। इदम् उक्तमेव, कुत्र उक्तम्? न च अर्थवत्ग्रहणस्य पूर्वसूत्रे चरितार्थता इति ग्रन्थेन उक्तमेव। अर्थवद्ग्रहणस्य पूर्वसूत्रे चरितार्थता न इति पूर्वेण ग्रन्थेन उक्तमेव, पुनः अत्र उत्तरार्थं तत् इति दार्ढ्याय उच्यते। पूर्वोक्तस्यैव अर्थस्य दृढीकरणार्थं पुनः उच्यते। पुनः पुनः उच्यते चेत् किं भवति? दृढः भवति पदार्थः। पुनः किं? निर्बद्धं सुबद्धं भवति, दृढं भवति तत् पुनः पुनः। किन्तु तदेव पुनः पुनः उच्यते चेत् किं भवति? तदनन्तरं सर्वे पलायन्ते। सः एकमेव पदार्थं पुनः पुनः वदति, पुनः पुनः वदति, आलस्यं भवति, जामिता भवति, पुनरुक्तिः भवति, दोषः। पुनरुक्तिः दोषः अस्ति। पुनरुक्तिः दोषः कदा अस्ति? यदा नाम दोषः नाम पुनरुक्तिः कोऽपि दोषः नास्ति। पुनरुक्त्या किं भवति? श्रोतुः जामिता भवति, आलस्यं भवति, श्रवणे आलस्यं भवति, तत् सः दोषः अस्ति, आलस्यमेव दोषः अस्ति। अतः पुनरुक्तेः दोषत्वं। किन्तु इदानीं किमस्ति? तथा पुनरुक्तिः अत्र नास्ति। पूर्वम् अन्येन प्रकारेण उक्तमस्ति, प्रसंगान्तरे उक्तमस्ति,
तस्यैव स्मारणम् इदानीं क्रियते दार्ढ्याय उत्तरार्थं तदिति तस्य स्मारणं क्रियते। इतः परं पुनः यदि उच्यते चेत् अस्माकं क्लेशः भवति। अतः वारद्वयम् उक्तम् अस्तु एतावता दृढं जातम् अस्माकम् उत्तरार्थं भवति तत्। अग्रे भाष्ये इति एवं हि तत्र भाष्यम् अर्थवदिति वर्तते। भाष्ये एतच्च सुप्तिगन्तं पदमिति भाष्ये ध्वनितम्। भाष्ये किमस्ति तो एवं हि तत्र भाष्यम्, तत्र एवं भाष्यमस्ति अर्थवदिति वर्तते। कृत्तद्धितान्तं चैवार्थवत् न केवलः कृत्तद्धिताः न केवलाः कृतस्तद्धिता वा। कृत्तद्धित इति सूत्रेण तद्ग्रहणं न कार्यम् इति। कृतद्धिते इति सूत्रे अन्तग्रहणं न कार्यम्। इदानीम् अन्तग्रहणं न कार्यम् इत्युक्ते इदानीं सूत्रे न कार्यम्। किमर्थं न कार्यम्? अर्थवदित्यनुवृत्तिसामर्थ्यात्। अग्रे पठतु, अग्रे तत्रैव पठतु, भवती एव पठतु। अन्तग्रहणं न कार्यम् इति अर्थवत् ग्रहणानुवृत्तिसामर्थ्यादेव चेष्टशार्थरास रामः इति कैवल्यः च ईदृशार्थलाभः नाम कृत्तद्धितान्तं कृदन्तं तद्धितान्तम् इति एतादृशस्य अर्थस्य लाभः अर्थवद्ग्रहणानुवृत्तिसामर्थ्यादेव भविष्यति इति कैयटः। तत्र कैयटोपाध्यायैः तथा उक्तमस्ति। एतत् सर्वम् अस्माभिः विचारितमस्ति। न कृतं न कार्यञ्च। संज्ञा यद्यपि संज्ञाविधौ प्रत्ययग्रहणे तदन्तग्रहणं नास्ति इति परिभाषया अत्र निषेधस्य प्राप्तिः अस्ति, तथापि तर्हि तदन्तग्रह कृदन्त तदादि तद्धितान्त तदादि इति अर्थः वक्तुं न शक्यते। तथापि किमुच्यते भविष्यति अर्थवद्ग्रहणानुवृत्तिसामर्थ्यात् अत्र भविष्यति अन्तग्रहणम्। अर्थवद्ग्रहणानुवृत्तिसामर्थ्यात् अर्थवदिति पदस्य अनुवृत्तिसामर्थ्यात् तत्र तदन्तग्रहणम्। भाष्यं प्रमाणं वर्तते, अर्थवदिति वर्तते, तत्र अर्थवदित्यस्य अनुवृत्तिः भवति इत्यत्र भाष्यं प्रमाणमस्ति। समुदायार्थारोपादिति समुदायार्थारोप अवयवे समुदायार्थारोपात् इन् अध्ययने इत्यादि अर्थनिर्देशस्तु तत्र अवयवे समुदायार्थारोपात् इति उक्तम्। कस्मिन् प्रसंगे उक्तम्? यतोहि निरर्थकः धातुः वर्तते, तस्य कोऽपि अर्थः नास्ति। प्रत्ययः अपि निरर्थकः वर्तते। अधीते यावकः इत्यादिषु स्थलेषु अधि उपसर्गपूर्वकस्यैव इङः प्रयोगदर्शनं वर्तते। तर्हि इङ अध्ययने इति अर्थनिर्देशः कथं पाणिनिना कृतम् इति चेत् तत्र अवयवे समुदायार्थस्य आरोपं कृत्वा तत्र इङ अध्ययने अर्थनिर्देशः कृतः। क्रियावाचकत्वम् आरोप्यते, आरोपितं क्रियावाचकत्वं। तत्र किम् उक्तम्? तेन तन्मात्रस्य क्रियावाचित्वनिबन्धन धातुत्वसिद्धिरिति भावः। तेन तन्मात्रस्य नाम इकारमात्रस्य क्रियावाचित्वनिबन्धन आरोपितं यत् अर्थवत्वं तदादाय इकारमात्रस्य धातुत्व क्रियावाचकत्वनिबन्धन धातुत्वसिद्धिः भवति। आरोपितम् अर्थवत्वम् आदाय क्रियावाचित्वं निबन्धनं निमित्तं यस्य तत् क्रियावाचित्व निबंधना अथवा सा क्रियावाचित्व निबंधना धातु संज्ञा अस्ति अग्रे क्रियावाचित्व निबंधन तर्हि क्रियावाचित्वं निबंधनं यस्य तत् क्रियावाचित्व निबंधनं
तच्च यत् धातु तच्च तद् धातुत्वम् क्रियावाचित्व निबंधन धातुत्वम् तस्य सिद्धिः क्रियावाचित्व निबंधन धातुत्व सिद्धिः तेन आरोपितार्थवत्वेन आरोपित क्रियावाचकत्वम् आदाय इङ् इत्यस्य क्रियावाचित्व निबंधन धातुत्वं सिद्ध्यति। अग्रे तत् क्रियावाचकत्वम् हाँ तत् आरोपितं तत् इति उक्तम् इति चेत् सत्यम्। तत् इत्यस्य कः अभिप्रायः? आरोपितं तत् इत्युक्ते आरोपितं क्रियावाचकत्वम्। तद् इति क्रियावाचकत्वम् इत्यस्य तत् क्रियावाचकत्वम् इति अग्रे अपि उच्यताम्। हाँ तदर्थविभागश्चेति तत्तदर्थविभागः प्रकृतिप्रत्यय विभागः तत्तदर्थविभागः सर्वः कल्पित एव परमार्थतस्तु स्फोट एव अर्थवान् इति सिद्धान्तात् इति मूले वर्तते। अत्र तत्तदर्थविभागः इत्यत्र कथं समासः? तत्तदर्थविभागः इत्यत्र कथं समासः? हाँ? तस्य तदर्थविभागः तस्य तस्य अर्थस्य विभागः तत्तदर्थः इति वर्तते। अत्र पूर्वं षष्ठी समासः तस्य तस्य अर्थः तत्तदर्थः। तत्र तस्य इति षष्ठ्यन्तं पदं यत् वर्तते तस्य नित्यवीप्सयो इत्यनेन द्वित्वं कर्तव्यम्। तस्य तस्य इति भवति नाम तत् घस् तद् घस् इति भवति अलौकिकविग्रहवाक्यं। तद् घस् तद् घस् इति भवति। अनन्तरम् अर्थसु इति वर्तते। तत्र तद् घस् तद् घस् इत्यत्र तत्र द्विवचनम् अस्ति खलु। तत्र स्थाने द्विवचनं स्थाने द्विवचनं नाम तद् घस् इति एकस्य तद् घस् इत्यस्य स्थाने तद् घस् इति आदेशः जातः। तद् घस् इत्यस्य स्थाने तद् घस् इति आदेशः जातः। तर्हि आदेशे जाते सति तत्र स्थानिवत् भावेन तद् घस् इत्येतत् स्थानिवृत्ति षष्ठ्यन्त तदादित्वं यद् वर्तते तद् घस् इत्यत्र षष्ठ्यन्त तदादित्वम् अस्ति न वा? तस्य षष्ठ्यन्त तदादित्वस्य आदेशे तद् घस् इत्यत्र आरोपः क्रियते। स्थान्यादेशभावः अस्ति तर्हि स्थानिनि वर्तमानं यत् तद् षष्ठ्यन्त तदादित्वं तस्य आदेशे तद् घस् इत्यत्र आरोपः आरोपं कृत्वा तस्य इदानीं तद् घस् इत्यस्य षष्ठ्यन्त तदादित्वं सम्पन्नं। तर्हि षष्ठी इति सूत्रेण षष्ठ्यन्त तदादेः सुबन्तेन सह समासः अर्थसु इति सुबन्तेन सह समासः क्रियते। तर्हि समाससंज्ञा भवति तद् घस् अर्थसु इत्यस्य। इदानीं समाससंज्ञायां सत्यां प्रातिपदिकसंज्ञा अनन्तरं सुपः लुक्। इदानीम् अत्र आदेशः वर्तते। अत्र तद् घस् इति आदेशः अस्ति। तर्हि आदेशे घस् इति वारद्वयं श्रूयमाणमस्ति खलु। तत्र सुप्त्वम् अस्ति वा? तत्र सुप्त्वम् अस्ति वा? तत् घस् इति यः स्थानी वर्तते तत् घस् इति यः स्थानी वर्तते तत्र यत् घस् इति वर्तते तत्र तु सुप्त्वम् अस्ति। किन्तु इदानीं तत् घस् इत्यस्य स्थाने आदेशः कः जातः? तद् घस् इति। तत्र आदेशघटकः यः घस् अस्ति तत्र सुप्त्वम् अस्ति इत्यत्र किमपि प्रमाणं नास्ति। तद् घस् इत्यत्र षष्ठ्यन्त तदादित्वं तु स्थानिवत् भावेन आगमिष्यति। तेन समासे क्लेशः नास्ति। तद् घस् इत्यै आदेशे षष्ठ्यन्त तदादित्वं स्थानिवत् भावेन आगमिष्यति। तर्हि षष्ठ्यन्त तदादेः सुबन्त तदादिना सह समासः भविष्यति। अर्थसु इत्यनेन समासः भविष्यति। षष्ठी समासः भविष्यति।
किन्तु इदानीं सुपः लुप् यदा कर्तव्यं तदानीं तद् गस् इति आदेशावयवभूतः यः गस् गस् वर्तते तत्र सुत्वम् अस्ति इत्यत्र किं प्रमाणं? किमपि प्रमाणं नास्ति। तर्हि उच्यते तत्र भाष्यप्रयोगेन भाष्यप्रयोगः एकः अस्ति अन्यान्यप्रादुर्भावः इति पंचमी अपादाने पंचमी इति सूत्रे भाष्ये अन्यान्यप्रादुर्भावः इति प्रयोगः कृतः। तत्रापि एवं अन्यस्य प्रादुर्भावः इति आसीत्। तत्र अन्यस्य इत्यस्य द्वित्वं नित्यवीप्सयोः इत्यनेन द्वित्वं कृत्वा स्थाने द्विर्वचनम् इति यदा स्वीक्रियते तदानीम् अन्यगस् इत्यस्य स्थाने अन्यगस् इति आदेशः भवति। अनन्तरं तत्र अन्यगस् इत्यत्र षष्ठ्यन्ततदादित्वं स्थानिवत् भावेन आदाय प्रादुर्भावसु इति सुबन्तेन सह तस्य समासः कृतः। समासे कृते सति तदनन्तरं तत्र भाष्यकारैः विभक्तीनां तत्र आदेशेपि या विभक्ति गस् विभक्ति वर्तते तस्याः अपि विभक्तेः लुक् कृतं। तर्हि अन्यथा अन्यान्य प्रादुर्भावः इति प्रयोगः कथं स्यात्? तस्मात् तादृश भाष्य प्रामाण्यात् इत्युक्ते अन्यान्य प्रादुर्भावः इति प्रयोगरूप भाष्य प्रामाण्यात् अस्माभिः आदेश घटकः यः गस् भवति तत्रापि सुत्वं स्वीक्रियते। इत्युक्ते अनस्तमितावयव भेदः आदेशः भवति। आदेशः सामान्यतः किं भवति? आदेशेषु अवयवानां भेदः न ज्ञायते किन्तु प्रकृतस्थले अनस्तमितावयव भेदः अयम् आदेशः स्वीक्रियते। इत्युक्ते अनस्तमितावयव भेदो नाम तद् गस् इति वर्तते खलु स्थानी तत्र अवयवः भिन्नः अस्ति। तद् इति पृथक् अस्ति गस् इति पृथक् अस्ति। तद् इति प्रकृतिः गस् इति प्रत्ययः। अवयवभेदः सम्यक् ज्ञायते अस्माभिः। तत्र अवयवभेदः न अस्तमितः। अस्तमितः नाम न अस्तं गतः अस्तं इतः अस्तं गतः नाम न लुप्तः। अवयवभेदः तत्र प्रतीयते स्फुटं कुत्र? स्थानिनि। तत् नस् इति स्थानी वर्तते तत्र तद् इति प्रकृत्यंशः अस् इति प्रत्ययांशः इति सम्यक् अस्माभिः भेदः तत्र प्रतीयते। अस्माभिः प्रतीतिः अस्ति। तद्वत् आदेशे अपि आदेशः अस्ति तद् गस् तत्रापि अनस्तमितावयव भेदः स्वीक्रियते भाष्य प्रामाण्यात्। अन्यान्य प्रादुर्भावः इति भाष्य प्रयोग प्रामाण्यात् आदेशः अपि कीदृशः अस्ति? अत्र अनस्तमितावयव भेदरूपः आदेशः नाम न अस्तमिताः अवयव भेदाः यस्य नाम अत्र आदेशेपि तत्र प्रकृत्यंशः प्रत्ययांशः इति भेदः वर्तते इति स्वीक्रियते। एवञ्च गस् आदेश घटकः यः गस् इति वर्तते सोऽपि इदानीं प्रत्ययः सुप् पदेन गृह्यते। तथा च तस्य सुपो धातु प्रातिपदिकयोजनेन लोपः भविष्यति। तथा च तत् गस् इति आसीत् गस् अनयोः लुप् जातम्। तर्हि तत् अर्थ इति षष्ठी समासे कृते तदर्थ इति समासः भवति। अत्र निष्पद्यते। पुनः तस्य षष्ठी समासः तत् अर्थस्य विभागः तत्तदर्थस्य विभागः तत्तदर्थ विभागः। अत्र क्लेशः नास्ति। आनुमानिक स्थान्यादेश भावेन आनीयतां तत्तु अस्ति एव। आनुमानिक स्थान्यादेश भावः किं कुत्र प्रातिपदिकत्वं? प्रातिपदिकत्वं किमर्थम् आनेयम्? अत्र षष्ठी समासः कर्तव्यः अस्ति।
तस्य तस्य अर्थः तत्तदर्थः कथं भवति समासः भवति कथं भवति तस्यैव इदानीं प्रक्रिया उच्यते द्वित्वं भवति तस्य तस्य इत्यस्य तद् घस् द्वित्वं भवति चेत् किं द्विप्रयोग द्विर्वचनं वा स्थाने द्विर्वचनं वा तर्हि आष्टमिकं द्वित्वमस्ति तत्र स्थाने द्विर्वचनं वर्तते एक यद्यपि द्विप्रयोग द्विर्वचनं षाष्ठं यद् द्वित्वमस्ति तद्विषये द्विप्रयोग द्विर्वचनं स्वीकृतमस्ति आष्टमिकं यद् द्वित्वं तत्र स्थाने द्विर्वचनं स्वीकृतं तर्हि स्थाने द्विर्वचनं वर्तते अत्र तर्हि स्थाने द्विर्वचनमस्ति चेत् स्थान्यादेशभावः एकस्य स्थाने आदेश नाम द्वित्वविशिष्टः आदेशः भवति तद् घस् इत्येकस्य स्थानिनः स्थाने तद् घस् इति आदेशः जातः तर्हि आदेशः जातश्चेत् इदानीम् आदेशे तेन सह इदानीं समासः कर्तव्यः तद् घस् इत्यनेन सह अर्थसु इत्यस्य समासः कर्तव्यः षष्ठी समासः तत् कथं भवेत् तर्हि तद् घस् इत्यत्र षष्ठ्यन्त तदादित्वम् आनेयं खलु षष्ठी समासः कदा भवति षष्ठ्यन्त तदादि यः भवति तस्य सुबन्त तदादिना सह समासः भवति तर्हि तद् घस् इति आदेशे षष्ठ्यन्त तदादित्वम् आनेयं तच्च स्थानिवत् भावेन आगच्छति तर्हि षष्ठ्यन्त तदादित्वम् आगतम् अर्थसु इति सुबन्त तदादि वर्तते पृथक् तर्हि अनयोः षष्ठी इति सूत्रेण समासः एवञ्च किं जातं तद् घस् अर्थसु इति जातं षष्ठी समासः जातः इदानीं सुपो धातु प्रातिपदिकयोः इत्यनेन सुपः लुक् वक्तव्यं तर्हि अर्थसु इत्यत्र तु सुपः लुक् वक्तुं शक्यते तत्र सम्यक् सु वर्तते इति ज्ञायते किन्तु तद् घस् इति तु आदेशभूतः वर्तते तत्र यः घस् वर्तते आदेशभूतः खलु स्थाने द्विर्वचनं स्वीक्रियते स्थाने द्विर्वचनं नाम एकस्य स्थाने द्वित्वविशिष्टः आदेशः भवति एकस्य स्थानिनः स्थाने द्वित्वविशिष्टः आदेशः केन सह षष्ठी के कयोः समासः तस्य अर्थः इत्यनेन तदर्थः इत्येव भवति तस्य तदर्थः इति न भवति अर्थः भिन्नः भवति तस्य अर्थः इति समासः भवति चेत् तदर्थः इति भवति पुनः तस्य तदर्थः इति भवति चेत् सः अभिप्रेतः अर्थः न लभ्यते अतः तत्र प्रक्रिया उच्यते एवं रीत्यैव समासः नित्यवीप्सयो इत्यनेन द्वित्वं कृत्वा तत्र स्थानिवत् भावेन षष्ठ्यन्त तदादित्वम् आनीय अनन्तरं षष्ठी इति सूत्रेण समासं कृत्वा अनन्तरं गसः लुक् कर्तव्यमस्ति तत्र भाष्यप्रयोग प्रामाण्यात् तस्मिन् आदेश घटकी भूते गसि अपि सुत्वं स्वीक्रियते प्रत्ययत्वं स्वीकृत्य तस्य लुक् क्रियते सुपो धातुः एवञ्च तद् घस् अर्थसु इत्यत्र सर्वासामपि सुविभक्तीनां लुकि कृते सति तत् अर्थ तत्तदर्थ इति निष्पद्यते इदानीम् अस्य पुनः अनेन षष्ठी समासः पुनः विभागः इति पदस्य कर्तव्यः तत्तदर्थस्य विभागः तत्तदर्थ विभागः इति एवम् अथवा सः अर्थ विभागः इति वा कर्मधारयः स्वीक्रियते तत्र अर्थस्य विभागः अर्थविभागः पुनः सः अर्थविभागः इति कर्मधारयः समासः नाम तत्सु अत्रापि तथैव प्रक्रिया सायं तत्सु इत्यस्य स्थाने नित्यवीप्सयो इत्यनेन तत्सु इति कृत्वा अनन्तरं तत्र प्रथमान्ततदादित्वम् आनेयम् अनन्तरम् अर्थविभागसु इत्यनेन कर्मधारया कर्तव्यः तर्हि तत्सु अर्थविभागसु अनन्तरं प्रातिपदिकसंज्ञा आदेश घटके सुप्रत्ययेपि भाष्यप्रामाण्यात् सुत्वं स्वीकृत्य सुपो धातु प्रातिपदिकयोः इति सूत्रेण सर्वासां विभक्तीनां लुकि कृते
तत् तदर्थ विभाग इति शब्दः निष्पद्यते। हाँ उच्यताम्। सुप्तम् आनीयते कुत्र इत्यत्र आदेशे आदेशघटकः यः घस् वर्तते तत्रापि सुप्त्वम् अस्ति, प्रत्ययत्वम् अस्ति भाष्यप्रामाण्यम्। अन्यान्य प्रादुर्भावः इति भाष्यप्रयोगप्रामाण्यात् तत्र सुप्त्वं स्वीक्रियते। अन्यथा सुप्त्वं तत्र वस्तुतः स तु आदेशभूतः खलु, तत्र न स्यात्। सामान्यतः नास्ति। तत्र आदेशे प्रायः किं भवति, अवयवानां तत्र भेदः लुप्तः भवति, तत्र अवयवभेदः अस्तमितो भवति सामान्यतः। किन्तु प्रकृते भाष्यप्रामाण्यात् अयम् आदेशः अनस्तमितावयवभेदः स्वीक्रियते। हाँ तस्य तस्येति कृतद्विर्वचने षष्ठी समासे स सोऽर्थविभागः इति कर्मधारे एव विभक्तिलुकी इदं साधु। कर्मधारे एव विभक्तिलुकी इदं साधु, तत्तदर्थविभागः इति इदं साधु। एतेन अन्यान्य प्रादुर्भावादिति सः अर्थविभागः तदैव कर्मधारयः। हाँ अपादाने पंचमी हाँ अपादाने पंचमी इति सूत्रस्थ अन्यान्य प्रादुर्भावः इति सूत्रस्थः अपादाने पंचमी इति सूत्रस्थः प्रयोगः व्याख्यातः। एतेन भाष्यप्रयोगोऽपि व्याख्यातः। भाष्यप्रयोगः अनेन विग्रह प्रदर्शनेन सोऽपि व्याख्यातः। अस्तु अग्रे। सुबन्तत्वमपि द्विप्रयोगपक्ष इव स्थाने द्विर्वचनपक्षे अपि आद्यन्तशब्दे प्रकृतित्वबुद्ध्या अन्त्यस्य शब्दे प्रत्ययत्वबुद्ध्या सूपपादम्। इदानीं सुबन्ततदादित्वं स्थाने द्विप्रयोग द्विर्वचन पक्षे किं भवति, तत्र इदानीं तत् घस् इति अस्ति खलु, तर्हि तत्र आद्यः यः तच्छब्दः अस्ति तत्र प्रकृतित्वबुद्धिः। इदानीं द्विप्रयोग द्विर्वचन पक्षे स्थान्यादेशभावः नास्ति, स्थान्यादेशभावः नास्ति। स्थाने द्विर्वचन पक्षे तु सुबन्त तदादित्वं स्थानी वृत्ति सुबन्त तदादित्वम् आदेशे आरोपयितुं शक्यते। स्थान्यादेश भावः यत्र भवति तत्र स्थानी वृत्ति धर्मस्य आदेशे आरोपः भवति खलु। तर्हि तद् घस् इत्यस्य स्थाने यदि तद् घस् इति आदेशः क्रियते तर्हि तद् घस् वृत्ति सुबन्त तदादित्वं तद् घस् इत्यत्र आरोपयितुं शक्यते। किन्तु दुःप्रयोगः यदि स्वीक्रियते, द्विप्रयोग पक्षे किं भवति, सुबन्तत्वं कथं, तद् घस् इत्यस्य स्थाने इदानीं तद् घस् इति आदेशः नास्ति, आवृत्तिः अस्ति। तद् घस् इत्यस्यैव पुनः प्रयोगः, पुनरुच्चारणं, द्विप्रयोगः, द्विवारं प्रयोगः, असकृत् प्रयोगः भवति, द्विप्रयोगः। तर्हि तद् घस् पुनः तद् घस् इति आवृत्तिः क्रियते। इदानीं द्विप्रयोगपक्षे सुबन्तत्वमस्य कथम् उपपाद्यते, कथं सुबन्तत्वम् इति चेत् तत्र आद्यः यः तच्छब्दः अस्ति तत्र प्रकृतित्वबुद्धिः क्रियते। अन्त्यः यः घस् अथवा स्य तस्य इति उच्यते चेत् स्य भवति, घस् इत्यस्य स्थाने स्य भवति, तस्य इति वा उच्यताम्। तर्हि तच्छब्दे तत्र प्रकृति आद्यः यः तच्छब्दः तत्र प्रकृतित्वबुद्धिः, अन्त्यः यः स्य शब्दः तत्र सुप्तबुद्धिः तत्र प्रत्ययत्वबुद्धिः। अन्त्ये
स्य शब्दे प्रत्ययत्व बुद्धि एवं रीत्या बुद्धिं कृत्वा अस्य समुदायस्य सुबन्त तदादित्वं स्वीक्रियते। न हि अन्यथा कथम् अस्य समुदायस्य सुबन्त तदादित्वं स्यात्? तद् घस् इत्यस्य तु सुबन्त तदादित्वम् अस्ति, किन्तु इदानीम् अस्माभिः सुबन्त तदादित्वम् अत्र तद् घस् इत्यत्र आनेयमस्ति। तत् कथं भवति तद् घस् इत्यत्र सुबन्त तदादित्वम्? तर्हि तत्र आद्ये प्रकृतित्व बुद्धि क्रियते, अन्त्ये प्रत्ययत्व बुद्धि क्रियते, सुप्त बुद्धि क्रियते चेत् इदानीं द्विप्रयोग पक्षे अपि अत्र सुबन्त तदादित्वं सम्पद्यते। तद्वत् स्थाने द्विर्वचन पक्षे यद्यपि स्थाने द्विर्वचन पक्षे स्थानिवत् भावेन आनेतुं शक्यते, तथापि अनयापि रीत्या आनेतुं शक्यते। स्थाने द्विर्वचन पक्षे द्विप्रयोग द्विर्वचन पक्षे च भेदः कः भवति इति चेत् यदि द्विप्रयोग द्विर्वचनं क्रियते चेत् तत्र अस् इति यद् वर्तते तयोः प्रत्ययत्वम् अस्ति, तयोः प्रत्ययत्वं वर्तते। तत्र भेदः जलं तत् अस् इति तत्र भेदः अस्तमितो न भवति। आदेशे किं भवति? भेदः अस्तमितो भवति तत्र विभागज्ञानं नास्ति। तत्र भाष्यप्रामाण्यात् अस्माभिः तत्र अनस्तमितभेदः आदेशः स्वीकर्तव्यो भवति। स्वीकृत्यापि तत्र षष्ट्यन्त तदादित्वं सम्पाद्य प्रयोगस्य साधुत्वम् उपपादयितुं शक्यते। अथवा रीत्यन्तरम् इयं रीतिः अपि यथा द्विप्रयोग द्विर्वचन पक्षे तत्र आदौ प्रकृतित्व बुद्धि अन्ते प्रत्ययत्व बुद्धिं कृत्वा तस्य सुबन्त तदादित्वं स्वीकृत्य यथा तत्र समासः क्रियते तद्वत् स्थाने द्विर्वचन पक्षे अपि तथा कर्तुं शक्यते इति इदानीम् उच्यते। तथापि कर्तुं शक्यते तदेव उच्यते। पश्यतु, पठतु। द्विप्रयोग पक्ष इव हाँ स्थाने द्विर्वचन पक्षे आद्ये अन्य शब्दे प्रकृतित्व बुद्ध्यान्तस्य अन्त्यस्य शब्दे प्रत्ययध्या सूपपादः तथापि कर्तुं शक्यते। नाम प्रकारान्तरम् उच्यते। स्थाने द्विर्वचन पक्षे पूर्वोक्ता या रीतिः तया रीत्या तु कर्तुं शक्यते एव, तत्र क्लेशः नास्ति कोऽपि, तया रीत्या कर्तुं शक्यते एव, अथवा अनयापि रीत्या कर्तुं शक्यते। द्विप्रयोग द्विर्वचन पक्ष इव अस्मिन्नपि पक्षे यथा तत्र कथं सुबन्त तदादित्वं समुदाये, तर्हि तत्र एवमेव तत्र सुबन्त तदादित्वं कथं सम्पादनीयम्? आद्ये प्रकृतित्व बुद्धिः कर्तव्या, अन्त्ये प्रत्ययत्व बुद्धिः कर्तव्या। तेनैव द्वित्वं क्रियते खलु, द्वित्वं क्रियते पदस्य। तर्हि पदस्य द्वित्वं क्रियते, पदस्य इत्यत्र षष्ठी वर्तते। षष्ठ्याः कः अर्थः? षष्ठ्याः यदि कर्मत्वम् अर्थः तर्हि पदस्य उच्चारणं द्वित्वविशिष्टम् उच्चारणं कर्तव्यम् इति अर्थः भवति। पदस्य इत्यत्र षष्ठी, पदस्य इत्यस्य अधिकारे वर्तते नित्यविप्सयोः। तर्हि पदस्य इत्यस्य अधिकारे अस्ति, पदस्य इत्यत्र षष्ठी वर्तते। षष्ठ्याः कः अर्थः? तर्हि षष्ठ्याः शेषे षष्ठी इत्यनेन शेषे षष्ठी वा अथवा उच्चारणम् इत्यस्य अध्याहारं कृत्वा कर्मणि षष्ठी वा, कर्तृकर्मणो कृति इत्यनेन कर्मणि षष्ठी वा, तर्हि तत्र उपपद विभक्ते कारक विभक्तिर्बलीयसी इति न्यायेन शेषषष्ठ्यपेक्षया कारक विभक्तेर्बलीयस्त्वात् कर्मणि षष्ठी वाच्या। कर्मणि षष्ठी यदि उच्यते चेत् तर्हि किं भवति? वीप्सायां पदकर्मकं द्वित्वविशिष्टम् उच्चारणं कर्तव्यम् इति नित्यवीप्सयो इत्यस्य अर्थः। तेन द्विप्रयोग द्विर्वचन पक्षः पर्यवस्यति। द्विवीप्सायां गम्यमानायां पदकर्मकं द्वित्वविशिष्टम् उच्चारणम्, इदानीम् उच्चारणद्वयं
तस्य तस्य इति द्वित्वविशिष्टम् उच्चारणं कर्तव्यम् इति अर्थः भवति यदि कर्मणि षष्ठी। यदि शेषे षष्ठी स्वीक्रियते अस्य पदस्य इत्यस्य अष्टमाध्यायस्थत्वेन असिद्धकाण्डस्थत्वेन तद्दृष्ट्या एतस्य असिद्धत्वात् अत्र कर्मणि षष्ठी न भवितुमर्हति, शेषे षष्ठी भवति इत्यादिकम् उक्त्वा यदि शेषे षष्ठी उच्यते चेत् तर्हि तत्र शेषे षष्ठी भवति चेत् पदस्य स्थाने, इदानीं स्थाने इत्यस्य उपस्थितिं कारयित्वा अनिर्धारित संबंध विशेषा षष्ठी स्थाने योगा बोध्या, तर्हि षष्ठी स्थाने योगा इत्यनेन स्थाने इत्यस्य उपस्थितिं कारयित्वा पदस्य स्थाने वीप्सायां गम्यमानायां पदस्य स्थाने द्वित्वं भवति इति अर्थः वक्तव्यः। वीप्सा वीप्सा किम् अस्ति इत्युक्ते पौनः पुण्यं पुनः पुनः इति भवति खलु। पौनः पुण्यं, पौनः पुण्येन सम्बन्धः व्याप्तुम् इच्छा वीप्सा, व्याप्तुम् इच्छा वीप्सा, कार्त्स्नेन सम्बद्धुम् इच्छा वीप्सा इति भवति। वृक्षं वृक्षं प्रतिसिञ्चति, वृक्षं वृक्षं प्रतिसिञ्चति इत्यस्य का अभिप्रायः? प्रत्येकं वृक्षेण संबद्धुं सेचनक्रियायाः सम्बन्धं कर्तुम् इच्छति सः, प्रतिवृक्षं सिञ्चति, प्रत्येकेन सह सम्बन्धेच्छा यदा भवति व्याप्तुम् इच्छा वीप्सा, तस्य तस्य अर्थः तत्तदर्थः। अत्र वीप्सायां द्वित्वं भवति, तत्तदर्थः इत्युक्ते इदानीं किमस्ति, प्रकृतिः अस्ति, प्रत्ययः अस्ति, तस्य तस्य इत्युक्ते सर्वस्य, तस्य प्रकृतेः प्रत्ययस्य सर्वस्य तत्तदर्थविभागः, तस्य तस्य अर्थः सर्वोऽपि कल्पितः इति। नाम यः प्रकृति यस्य कस्यापि अर्थः अत्र शास्त्रेण उच्यते, प्रकृतेः अर्थः प्रत्ययस्य, सः सर्वोऽपि अर्थः कल्पितः एव। सर्वैः सह अत्र सम्बन्धेच्छा वर्तते, अतः वीप्सायां द्वित्वं कृत्वा तस्य तस्य अर्थः तत्तदर्थः इति एवं रीत्या समासः सर्वस्य ग्रहणं भवति, प्रकृतेः प्रत्ययस्य सर्वस्य। अवगतं खलु? तर्हि एवं रीत्या अत्र तत्तदर्थविभागः इति पदस्य पदे समासः कर्तव्यः। अग्रे सर्व इति अग्रे उच्यतां सर्व इति किम्? सर्वः कल्पित एव, कल्पित एव। अग्रे उच्यतां सर्व इति अग्रे धातुपसर्ग विभागः वृत्तिष्वेकार्थी भावश्च वृत्तिषु एकार्थी भावश्च सर्वः कल्पितः, वृत्तिषु एकार्थी भावोऽपि कल्पितः अस्ति, यतोहि वाक्यस्फोटस्यैव मुख्यत्वात्। राजपुरुषः इत्यत्र यः एकार्थी भावः इति अस्माभिः उच्यते खलु, शक्तिः वृत्तिः, वृत्तिषु सर्वत्र कृदन्तेषु तद्धितान्तेषु एकार्थी भाव रूपं सामर्थ्यम् अस्ति, तथा अस्ति तथा वस्तुतः नास्ति, किमपि नास्ति, सर्वं मिथ्या उच्यते, सर्वम् अनृतम् उच्यते, सर्वं कल्पितम् उच्यते अस्माभिः। वास्तविकं तत्र वृत्तौ एकार्थी भावादिकं किमपि नास्ति। यो किमर्थं नास्ति? एकार्थी भाव नाम विशिष्ट एकोपस्थिति जनकत्वम् इति वक्तव्यम्, विशिष्टार्थोपस्थिति जनकत्वम् इति वक्तव्यम्। अर्थोपस्थिति जनकत्वं वाक्ये एव अस्ति, अन्यत्र कुत्रापि नास्ति। अर्थोपस्थिति जनकत्वं तु केवलं वाक्यस्फोटे एव मुख्यं वर्तते, अन्यत्र कुत्रापि नास्ति। वाक्यस्फोटः अर्थोपस्थिति जनकः, यद्यपि न श्रूयते वाक्यस्फोटः, तथापि अर्थोपस्थिति जनकः स एव भवति। श्रूयमाणः यः भवति शब्दः सः वैखरी ध्वनि इति उच्यते, तेन वैखरी ध्वनिना तस्य अभिव्यक्तिः भवति, तेन अर्थस्य उपस्थितिः भवति। अवगतं? स्वयं श्रूयमाणः नास्ति सः, तथापि अर्थोपस्थिति जनकत्वं प्रतीति जनकत्वं तत्रैव अस्ति। यथा इन्द्रियं
चक्षुरिन्द्रियमस्ति, चक्षुरिन्द्रियेण सर्वं द्रष्टुं शक्यते। यत्र रूपमस्ति सर्वं द्रष्टुं शक्यते न वा? महत्त्वपरिमाणमस्ति, रूपमस्ति, उद्भूतरूपमस्ति, एतत् सर्वं द्रष्टुं शक्यते चक्षु। किन्तु स्वयं चक्षुरिन्द्रियेण चक्षुरिन्द्रियस्य दर्शनं भवति वा? न भवति। स्वयं प्रत्यक्ष अविषयत्वेपि प्रत्यक्षप्रतीति जनकत्वं तत्र वर्तते। प्रत्यक्षप्रतीति जनकत्वं तत्र वर्तते। तद्वत् वाक्यस्फोटेऽपि प्रत्यक्षविषयत्वं नास्ति। श्रुति गोचरः सः न भवति, तथापि प्रतीतिजनकत्वं तत्र वर्तते। प्रतीतिजनकत्वं तत्र अस्ति। वाक्यार्थप्रतीतिजनकत्वं तत्रैव अस्ति, मुख्यं तत्रैव अस्ति। तद्घटकेषु पदेषु किमपि न, घटकानि पदान्येव न सन्ति तत्र। तत्र पदान्येव न सन्ति। किम् अभिप्रायः? कस्य अभिप्रायः? वाक्यस्फोटः यः वर्तते सः निरवयवः। तत्र अवयवः नास्ति, किमपि पदं नास्ति, पदं नास्ति, प्रकृतिः प्रत्ययः एतत् सर्वं किमपि नास्ति। तत्र निरवयवः। तथापि अर्थबोधजनकत्वं तत्रैव अस्ति। मुख्यम् अर्थबोधजनकत्वं तत्रैव अस्ति। मुख्यम् अर्थबोधजनकत्वं तत्रैव वर्तते। अन्यत्र कल्पितम् अर्थबोधजनकत्वं। तर्हि विशिष्टैकोपस्थितिजनकत्वं यदि एकार्थी भाव रूप सामर्थ्यमिति उच्यते तदपि वृत्तौ उच्यते अस्माभिः। तत् कल्पितमेव। वृत्तिषु एकार्थी भावोऽपि कल्पितः एव। हाँ अग्रे स्फोट एवेति। परमार्थतस्तु स्फोट एव अर्थवान् इति सिद्धान्तात्। स्फोट एवेति। पदरूपो वाक्यरूपो वेत्यर्थः। अत्र उभयं स्वीकृतं। पदस्फोटः एवं वाक्यस्फोटः। वर्णस्फोटः त्यक्तः। वर्णस्फोटो नाम प्रकृतिः प्रत्ययः। पदस्फोटः त्यक्तः। अत्र पदस्फोटः एवं वाक्यस्फोटः स्वीकृतः। वस्तुतस्तु सिद्धान्ते वाक्यस्फोटः एव मुख्यः। पदस्फोटोऽपि तत्र नास्ति सिद्धान्ते। वाक्यस्फोटः एव मुख्यः वर्तते। किन्तु अत्र पदस्फोटः वाक्यस्फोटः एतद्वयं स्वीकृत्य उच्यते। सः अर्थवान् स एव भवति। पदस्फोटः एवं वाक्यस्फोटः एव अर्थवान्। लोकानां तत्रैव शक्तिग्रहेण बोधादिति भावः। कुतः? तर्हि लोकानाम् आपामराणां लोकानां सर्वेषां व्याकरणं ये न पठन्ति, साहित्यादिकं पठन्ति, न्यायादिकं पठन्ति अथवा अन्यत् शास्त्रं पठन्ति, तेषामपि बोधः कस्मात् भवति? पदादेव भवति अथवा वाक्यात् भवति। तर्हि तत्रैव वाक्ये एव अर्थोपस्थितिजनकत्वं मुख्यमस्ति। तेषाम् इदं ज्ञानं नास्ति, इदं प्रथमान्तमस्ति वा, इदं द्वितीयान्तमस्ति, इदं षष्ठ्यन्तमस्ति, अत्र तत्सर्वं न ज्ञायते। वैयाकरणैरेव ज्ञायते सम्यक्। इदं अत्र प्रथमान्तमस्ति, इदं द्वितीयान्तमस्ति, एतत् सर्वं वैयाकरणात्। लौकिकानां तथा ज्ञानं नास्ति। लौकिकाः इत्युक्ते आपामराः ये लौकिकाः। सर्वेपि शास्त्रज्ञाः न भवन्ति खलु। सर्वेषां तथा ज्ञानं नास्ति, किन्तु बोधस्तु भवति वाक्यात्। तत्र न ज्ञायते का प्रकृतिः कः प्रत्ययः एतत् सर्वं न ज्ञायते, किन्तु बोधः सम्यक् भवति। इदानीं बालः भवति, तस्य इदानीं प्रयोजकवृद्धः किञ्चित् वाक्यं वदति। कश्चन वृद्धः किञ्चित् वाक्यं वदति, तद्वाक्यं श्रुत्वा एकः अपरः किमपि कर्म करोति। गाम् आनय इति वदति चेत् सः गत्वा गाम् आनयति। कदाचित् वदति अश्वम् आनय इति वदति चेत् सः गत्वा अश्वम्। एतत् सर्वम् अयं पश्यति बालः। अस्य किं प्रकृतिप्रत्ययज्ञानमस्ति वा? किमपि नास्ति। तथापि बोधः जायते अस्य। आवापोद्वापाभ्याम् अस्य शक्तिग्रहः भवति। वाक्ये एव शक्तिग्रहः भवति। तत्रैव शक्तिग्रहः अस्य भवति। तस्यैव मुख्यम् अर्थवाचकत्वं वर्तते वाक्यस्यैव। अतः स एव नाम मुख्यम् अर्थबोधकत्वं तत्रैव अस्ति। तस्मात्
अन्यत्र सर्वत्र कल्पितमेव अर्थवत्वं वर्तते। प्रकृतौ केवल प्रकृतौ केवले प्रत्यये अर्थवत्वं कल्पितमेव अर्थवत्वं वर्तते, मुख्यम् अर्थवत्वं नास्ति। अग्रे अतएव तस्य परमार्थत्वम्। अतएव तस्य परम लोके अर्थबोधजनकत्वादेव तस्य परमार्थत्वं। तस्य परमार्थत्वं कुतः मुख्यत्वं? लोके अर्थबोधजनकत्वादेव तस्य मुख्यत्वं वर्तते। वाक्यस्फोटस्य मुख्यत्वं लोके अर्थबोधजनकत्वादेव। शास्त्रेण प्रकृतिप्रत्यय विभाग व्युत्पादनेन विशिष्टपदमिव तत्तदर्थबोधनद्वारा विशिष्टे पदे विशिष्टार्थबोधकत्वमेव बोध्यते। विशिष्टार्थबोधकत्वमेव बोध्यते। शास्त्रेण किं क्रियते? शास्त्रेण प्रकृतिप्रत्यय विभाग ज्ञानं क्रियते। प्रकृतिप्रत्यय विभाग ज्ञान द्वारा विशिष्ट पद ज्ञानं कार्यते। रामः इत्यत्र राम इति प्रकृतिः, सु इति प्रत्ययः इत्यादि शास्त्रेण बोध्यते। तेन किं भवति? रामः इति विशिष्टस्य पदस्य प्रकृति विशिष्टस्य प्रत्ययरूपस्य पदस्य ज्ञानं भवति। पुनः तत्तदर्थस्यापि राम इत्यत्र रमु क्रीडायाम् इति धातुः वर्तते, तस्मात् अधिकरणे घय प्रत्ययः भवति। तदनन्तरं राम इति कृदन्तं निष्पद्यते, अनन्तरं सुप्रत्ययस्य एकत्वम् अथवा प्रातिपदिकार्थः इत्यादि रीत्या तत्र प्रकृत्यर्थस्य निरूपणं प्रत्ययार्थस्य निरूपणमपि क्रियते। तद्वारा विशिष्टार्थबोधकत्वं पदे अस्ति इति बोध्यते। तत्र अन्ततो गत्वा वाक्यस्यैव नाम वाक्यस्फोटस्य प्रतिपादने एव तात्पर्यमस्ति शास्त्राणामपि। तत्र तस्मिन् अर्थे तात्पर्यं नास्ति। उपायरूपेण एतत् सर्वं स्वीकृत्य अत्र इयं प्रकृतिः अयं प्रत्ययः अस्य अयमर्थः अस्य अयमर्थः एवं रीत्या बोधयित्वा अन्ततो गत्वा विशिष्टार्थबोधकत्वं वाक्ये अस्ति इत्येव व्युत्पाद्यते। इत्येवं शास्त्रेण व्युत्पाद्यते। अस्तु अग्रे वाक्यस्फोटस्य अर्थमध्ये किञ्चित् अन्यत् कारणं स्वीकर्तव्यम् अथवा स्वयमेव तत्र अन्यत् कारणं नाम शक्त्याश्रयत्वं तत्रैव स्फोटे एव वक्तुं शक्यते। शक्त्याश्रयत्वम् अन्यत्र वक्तुं न शक्यते। यथा निरर्थकपदानां समूहः तत्र नाम वदामः, तत्र वाक्यत्वमेव न सम्भवति। तत्र वाक्यत्वमेव नास्ति। यतोहि तत्र पदानां साकांक्ष नाम इदानीमेव यथा दशदाणिमानि तत्र पदानामेव नाम साकांक्षपदसमूहः वाक्यं, साकांक्षाणां पदानां समूहः वाक्यं भवति। निराकांक्षपदसमूहस्य वाक्यत्वमेव नास्ति। नाम नाम तदेव पद परस्परं तत्र पदेषु तत्र सम्बन्धभावादेव तत्र साक्षात् वाक्ये वाक्यत्वं नास्ति। अतः वाक्यस्य व्याप्यत्वे नाम अर्थवत्वे अन्यत् किञ्चित् तथा नाम अवयवाः सन्ति, ते कारणतया वक्तुं शक्यन्ते न वा? वाक्यस्य वा नाम वाक्यम् इति यत् श्रूयमाणं यद् वाक्यमस्ति, श्रूयमाणं यद् वाक्यमस्ति तत्र अस्माभिः किं चिन्त्यते? रामः ग्रामं गच्छति इति वाक्यं श्रूयते, तदिदं वाक्यम् इति उच्यते। तत्र रामः इति एकं पदमस्ति, ग्रामम् इति एकं पदमस्ति, गच्छति इति एकं पदमस्ति। रामः इत्यस्य कश्चिदर्थः, ग्रामम् इत्यस्य कश्चिदर्थः, गच्छति एतेषाम् अर्थानां परस्परम् आकाङ्क्षा वर्तते। अतः साकाङ्क्षपदानां समूहः अयं वर्तते इति कृत्वा इदमेकं वाक्यम् इति व्यवहारः अस्माभिः क्रियते। एवं रीत्या क्रियते खलु? तत्सर्वं कल्पितम् अस्ति। अस्माकं सिद्धान्ते किमस्ति? एतत् सर्वं रामः इति कस्यचित् अर्थस्य वाचकः न, ग्रामम् इति कस्यचित् अर्थस्य वाचकः। अर्थवाचकत्वम् अस्माभिः स्वीक्रियते, कल्पितं तद् वाचकत्वं। वास्तवं वाचकत्वम् अत्र यत् प्रकृते निरूप्यमाणमस्ति तत् किमस्ति? वास्तवं वाचकत्वं स्फोटस्य अस्ति, वाक्यस्फोटस्य अस्ति। सः निरवयवः, तत्र पदानि न सन्ति, तत्र पदादीनां विभागः नास्ति। इतः अस्माकं बुद्धिपरिकल्पितः विभागः अस्ति। रामः इति पदं, तत्रापि प्रकृतिः इयं, प्रत्ययः अयम्, एतत् सर्वम् अस्माभिः कल्प्यते इति इदानीं प्रकृते निरूप्यमाणः विषयः अयं वर्तते। तत्रापि नाम योग्य अयोग्य नाम यत्र वाक्यम् अस्ति यत्र नास्ति
तयोः भेदनिरूपकं किञ्चित् भवतु। हा तत्र अस्ति भवद्भिः उक्तं खलु निराकाङ्क्षपदसमूहः भवति चेत् तत्र वाक्यं न भवति दश दाडिमानि षड् अपूपाः इति उच्यते चेत् तन्न वाक्यं तद् वाक्यं न यदि परस्पर अर्थानाम् आकाङ्क्षा नास्ति इति कृत्वा तस्य वाक्यत्वव्यवहारः अस्माभिः न क्रियते वाक्यत्वव्यवहारः अस्माभिः न क्रियते अवगतं वा न भवतां प्रश्नः कः मूलं तु तदेव यदि साक्षात् अवयवः अनन्तरं प्रकल्प्यन्ते चेत् नाम पद प्रकृति इत्यादिकम् अनन्तरं प्रकल्प्यते चेत् तर्हि पूर्वमेव कस्यचिदपि अर्थवतः अनर्थवतः वा कल्पनां विधाय अनन्तरम् अंशेषु अर्थवत्ता कल्प्यते चेत् कदा केषाञ्चिदपि भविष्यति नाम निरर्थकानामपि एक नाम स्फोटे तत्र अर्थवत्ता भवति अस्ति वास्तवम् अर्थवत्तं तत्र वास्तविकी तत्र अर्थवत्ता तत्र भवति अनन्तरं प्रकृति प्रत्ययेषु सा कल्प्यते तर्हि इति कृत्वा अनर्थवतां वाक्यानाम् अपि कदाचित् प्रकृति भेदादिकं कृत्वा अन्ये निरूपयितुं शक्नुवन्ति इदानीं किमस्ति दश दाडिमानि षड् अपूपाः इति इत्यस्मात् कः बोधः भवति अस्य बोधजनकत्वं समुदायस्य बोधजनकत्वं नास्ति नास्ति अस्य समुदायस्य बोधजनकत्वं नास्ति अतः अस्य वाक्यत्वमेव नास्ति नाम निराकाङ्क्ष प्रतिपत्ति जनकत्वम् अस्य समुदायस्य नास्ति दश दाडिमानि षड् अपूपाः अनेन पदसमुदायेन निराकाङ्क्षबोधः न भवति तस्मात् अस्य वाक्यत्वम् अस्माभिः न स्वीक्रियते तदेव नाम वाक्यस्य वाक्यत्वे अन्यानि अपि कारणानि उच्यते खलु साकाङ्क्षपदसमूहत्वम् अपेक्षितं खलु तदपेक्षितं हा पदानां समूहः वाक्यं केषां पदानाम् आकाङ्क्षा योग्यता शक्तिमतां पदानां समूहः तत्तु अपेक्षितमेव तस्यैव वाक्यत्वं वाक्यत्वव्यवहारः तस्यैव भवति नाम अवयवानां कल्पना अनन्तरं भवतु नाम तथापि साकाङ्क्षपदानां समूहः एव तद् इदानीं भवद्भिः उच्यते अवयवानां कल्पना अनन्तरम् एव इदानीं साकाङ्क्षपदानां समूहः इति उच्यते खलु पदानि सर्वाणि कल्पितान्येव अस्माभिः किं क्रियते अस्माभिः सर्वं पूर्वं बुद्धौ परिकल्प्यैव लक्षणादिकं प्रणीयते तस्य पदानि यानि वस्तुतः पदानि न सन्ति वस्तुतः पदानि नैव सन्ति तत्र वाक्यं स्फोटरूपं यद् वाक्यम् अस्ति तदेव अर्थवाचकं भवति तदेव अर्थस्य बोधकं भवति वस्तुतः तत्र अवयवाः केऽपि न सन्ति पदानि न सन्ति पदेषु प्रकृतिवर्णाः न सन्ति किमपि नास्ति तत् निरवयवं वस्तुतः निरवयवम् किन्तु परन्तु तस्मात् बोधः जायते इति कृत्वा बोधः जायते तस्मादेव बोधः इदानीं वैखरी ध्वनिः या वर्तते यः वर्तते वैखरी ध्वन्यात्मकः यः समुदायः वर्तते तत्र अर्थबोधकता वास्तविकी न संभवति शक्त्याश्रयत्वं तस्य न संभवति बहुधा खण्डितमस्ति तत्र शक्त्याश्रयत्वं तस्मिन् ध्वन्यात्मके समुदाये न संभवति हाँ तस्य गणिके उत्पादविनाशशालित्वात् तत्र अर्थबोधजनकता नास्ति समुदाय एव नास्ति सः समुदाय एव न भवति समुदायस्य सत्तैव न सम्भवति तस्य तर्हि तत्र कथं शक्तिः कल्पयितुं शक्यते शक्तिः न कल्पयितुं शक्यते अन्यथा नष्टः घटः जलवान् इत्यपि स्यात् तथा मंजूषायाम् उक्तमस्ति तस्मात् तत्र कश्चन नित्यः स्वीकर्तव्यः स्फोटात्मकः स्वीकर्तव्यः नाम स्फोटात्मकात् वाक्यात् जायमानः यः बोधः वर्तते तेन बोधेन एव एतत् ज्ञातुं शक्यते नाम अत्र साकाङ्क्षपदानां समूहः इति नाम सः बोधः भवति इदानीं स्फोटात्मकं वाक्यं यद् वर्तते तस्य निर्वचनम् अस्माभिः कर्तव्यमस्ति
बोधस्तु पदानां निर्वचनादिकं विनापि भवत्येव आपामराणां बोधा भवति यस्य इदं ज्ञानं नास्ति अत्र रामः इति प्रथमान्तमस्ति ग्राममिति द्वितीयान्तमस्ति अत्र द्वितीया भवति अं भवति एतत् सर्वम् अमि पूर्वा एतत् सर्वं यः न जानाति तस्यापि राम ग्रामं गच्छति इति वाक्यात् बोधा भवत्येव तर्हि इदानीं वैखरीध्वन्यात्मकः यः समुदायः अस्ति तेन बोधः यः भवति तत्र अर्थबोधजनकत्वं प्रतीयते किन्तु तद् अर्थबोधजनकत्वं वास्तवं नास्ति वास्तवम् अर्थबोधजनकत्वं निरवयवे वाक्यस्फोटे एव वर्तते तस्य व्युत्पादनार्थम् अस्माभिः अवयवाः शास्त्रकारैः अवयवानां कल्पना क्रियते अवयवानां कल्पनां कृत्वा तस्य अवयवस्य अर्थानां कल्पनां कृत्वा तस्य व्युत्पादनं क्रियते किन्तु शास्त्रकाराणां कस्य व्युत्पादने मुख्यं तात्पर्यमस्ति अवयवानां व्युत्पादने तात्पर्यं नास्ति तेषामपि अवयवार्थनिरूपणद्वारा वाक्यार्थनिरूपणे एव तात्पर्यं वर्तते एवं प्रकृतिप्रत्यय विभाग द्वारा विशिष्ट पदस्फोटः यदि स्वीक्रियते चेत् पदं वर्तते तत्र प्रकृतिः प्रत्यय नाम पदं वर्तते तत्र पदस्य बोधकत्वमस्ति पदस्फोटः इति पक्षे तर्हि विशिष्टपदस्य अर्थबोधकत्वव्युत्पादने एव तेषां तात्पर्यमस्ति न तु प्रकृतेः प्रत्ययस्य अयं वास्तवः अर्थः इति बोधने तात्पर्यं तेषां नास्ति सः सर्वोऽपि कल्पितः विभागः अस्ति शास्त्रप्रक्रिया निर्वाहार्थम् एतादृशी कल्पना शास्त्रकारैः कृता वर्तते यतोहि अन्या गतिः नास्ति निरवयवस्य बोधः साक्षात् अस्माभिः कारयितुं न शक्यते निरवयवस्य बोधः साक्षात् भवितुं न किञ्चित् कल्पयित्वा अनन्तरं वास्तविकं तत्त्वं बोधनीयं भवति तदेव असत्ये वर्त्मनि स्थित्वा ततः सत्यं समीहते इत्यस्य अभिप्रायः अग्रे जातम् इदं प्रकरणं समाप्यताम् इदं प्रकरणं समाप्तम् असत्ये वर्त्मनि इति वा दीयताम् समाप्यताम् इदं शास्त्रेण प्रकृतिप्रत्ययविभागव्युत्पादनेन विशिष्टपदस्येव तत्तदर्थबोधनद्वारा विशिष्टे पदे विशिष्टार्थबोधकत्वमेव बोध्यते उपलालना इत्यस्य इदानीं पूर्वं कारिकाया उक्ता उपायाः शिक्षमाणानां बालानाम् उपलालना तत्र शिष्यमाणानाम् इत्यपि पाठान्तरम् उपायाः शिष्यमाणानां बालानाम् उपलालना उपलालनाः इत्यस्य कः अभिप्रायः तत्र किम् उक्तम् उपलालनाः उपलालनः इत्यस्य भवन्ति इति शेषः अत्र भवन्ति इति शेषः योजनीयः उपलालनाः भवन्ति उपायाः उपलालनाः भवन्ति बालानां शिक्षमाणानां बालानाम् उपायाः उपलालनाः भवन्ति मिथ्याभूताः वञ्चनास्थानापन्नाः भवन्ति न तु वास्तवाः भवन्ति न तु वास्तवः इति भावस्तदाः असत्ये न तु वास्तवः इति भावः इति तात्पर्यम् अस्ति अग्रे आरोपिते इत्यर्थः असत्ये इत्युक्ते आरोपिते आरोपितं यत् तत् असत्यं सत्यं नाम यद् अनारोपितं भवति आरोपितं यद् भवति तत् किं भवति आरोपविषयीभूतम् अस्ति चेत् असत्यमेव भवति यथा शुक्तौ रज्जु रज्ज्वां शुक्तौ रज्जु सर्पः नहीं भो शुक्तौ रजतं यदस्ति तत् आरोपितमस्ति रज्ज्वां सर्पः अस्ति आरोपितः सः मिथ्याभूतः मिथ्या कथं मिथ्यात्वं तस्य आरोपितत्वादेव मिथ्या मिथ्यात्वं नाम किं तत्र बहुविधाः परिष्काराः सन्ति तर्हि इदमपि आरोपितम् पदानि सर्वाणि आरोपितानि कल्पितानि
न तु वास्तवानि। हाँ हाँ असत्ये आरोपिते इत्यर्थः। लोकानां तत्तच्छब्दजन्यबोधानुपयोगित्वात् तत्त्वम्। तत्त्वम् आपामराणां तत्तत् शब्दजन्य बोधानुपयोगित्वाद् आरोपितम्। आरोपितम् आपामराणां तु वाक्यादेव बोधः भवति। तत्र तत्तत् प्रकृति प्रत्यय जन्य बोधः तेषाम् उपयोगात् आपामराणां कृते उपयोगः नास्ति। प्रकृति प्रत्ययानाम् उपयोगः नास्ति, तत्र वाक्यादेव बोधः भवति। अतः तत्र प्रकृति प्रत्ययानां यत् अर्थवत्वम् अस्ति, बोधजनकत्वम् अस्ति, अपामराणाम् इत्युक्ते साधारणानां सर्वेषां ये शास्त्रानभिज्ञानं, ये शास्त्रं न पठन्ति, इदानीन्तने काले तु बोधः न भवति आपामराणां। कस्मिंश्चित् काले यदा संस्कृतभाषायाः व्यवहारः आसीत् तदानीं कदाचित् सर्वेषामपि बोधः भवति स्म। हाँ, भोजराजस्य काले संस्कृतभाषायाः यदा व्यवहारः आसीत् तदानीम् आपामराणामपि बोधः वाक्येन भवति स्म। कदाचित् आसीत् सः कालः कदाचित् अवश्यम् आसीत्, तत्र संशयो न कर्तव्यः। तो कालः इदानीं बहु प्राचीनकालादेव एतत् सर्वम् अस्माकं प्रचलति। अस्माभिः अनुमातुं न शक्यते कियत् प्राचीनमस्ति, एतत् सर्वम् अस्माभिः अनुमातुं न शक्यते। अस्तु, लोकानां तत्तच्छब्दजन्यबोधानुपयोगित्वात् तत्त्वम्। तत्त्वम् आरोपितत्वम्। सत्यमिति। सत्यं विशिष्टशक्त्या बोधकं पदादित्यर्थः। असत्यं समीहते, ततः सत्यम् असत्ये वर्त्मनि स्थित्वा ततः सत्यम्। इदानीम् असत्यं किम्? अस्याः प्रकृतेः अयमर्थः, अस्य प्रत्ययस्य अयमर्थः, एतत् सर्वम् असत्यम्। एतत् बोधद्वारा सत्यम् इत्युक्ते विशिष्टं यत् पदमस्ति, पदस्फोटः, तस्मिन् तस्य पदस्य एतदर्थम् एतद्विशिष्टार्थवाचकत्वम् अस्ति इति। सत्यं पदस्फोटः इत्यस्मिन् पक्षे पदं सत्यमस्ति, पदे मुख्यम् अर्थवाचकत्वम् अस्ति। मुख्यम् अर्थवाचकत्वं कुत्र अस्ति? पदे। तत्र विभागो नास्ति वर्णानां, नाम प्रकृति प्रत्ययानां विभागः नास्ति, सः सर्वोऽपि कल्पितः। सः सर्वोऽपि कल्पितः, तत्तदर्थ विभागः, प्रकृति प्रत्यय विभागः सः सर्वोऽपि कल्पितः अस्ति। मुख्यं वाचकत्वं पदे, किन्तु शास्त्रेण किं क्रियते? अस्याः प्रकृतेः अयमर्थः, अस्य प्रत्ययस्य अयमर्थः इति असत्ये वर्त्मनि स्थित्वा आरोपितं सर्वं बोधयित्वा, प्रकृतेः अर्थवाचकत्वं प्रत्ययस्य अर्थ सर्वम् आरोपितं बोधयित्वा किं क्रियते? मुख्यं यत् वाचकत्वम् अस्ति, अर्थवाचकत्वं, तस्य ज्ञानं कार्यते। तस्यैव ज्ञानं भवतु इत्यत्रैव तात्पर्यमस्ति खलु शास्त्रस्य। इत्यत्रैव तात्पर्यमस्ति। विशिष्टस्य विशिष्टार्थवाचकत्वं यत् वर्तते मुख्यं पदस्फोटे, तद्व्युत्पादनार्थं तत्प्रतिपादनार्थमेव एतत् सर्वं कल्पितं भवति। एषा कारिका पदस्फोटं योजयति अथवा वाक्यस्फोटपक्षेपि योजयितुं शक्यते, पदस्फोटपक्षेपि योजयितुं शक्यते। अत्र ग्रन्थकारैः शब्दरत्नकारैः उभयत्र योजितमस्ति। पदस्फोटः वाक्यस्फोटो वा उभयं स्वीकृतं, किन्तु सिद्धान्ते तु वाक्यस्फोट एव अस्ति। तत्र अन्तिमः सिद्धः अतिनिष्कर्षः वाक्यस्फोटः। सत्यं विशिष्टशक्त्या बोधकं पदादित्यर्थः। स्युरिति। किं कुत्र आगतं स्युः? कथमन्यथा इमो द्विर्वचनम् अडादयः स्युः। अडादयश्च स्युः। कथमन्यथा इत्युक्ते इदानीम् आरोपितत्वम् आरोपितं तत् अस्ति, वाचकत्वम् अस्ति तत्र इङ् इत्यत्र, तदादायैव तस्य क्रियावाचित्वनिबन्धनधातुत्वसिद्धिः। कथम् अन्यथा? अन्यथा यदि तस्य धातुत्वं न स्यात् तर्हि द्विर्वचनम् अडादयश्च। तत्र सर्वत्र द्विर्वचनविधायकशास्त्रे धातोः इति वर्तते, अडादिविधायके शास्त्रे धातोः इत्यस्य सम्बन्धः वर्तते खलु। यदि धातुत्वं विना तस्य द्विर्वचनम् अडादयः एते सर्वे न भवितुमर्हन्ति। धातुत्वं वक्तव्यं, धातुत्वं च क्रियावाचकस्यैव।
क्रियावाचकस्यैव धातुसंज्ञा भवति तर्हि क्रियावाचकत्वम् इङि वक्तव्यम् इकारे तर्हि आरोपितं क्रियावाचकत्वमेव स्वीकृत्य तस्य धातुसंज्ञा वक्तव्या कथमन्यथा इवो द्विर्वचनादि अडादयश्च स्युः इति उक्तं मूले स्युरिति अधिजगे अध्यगिष्ट न स्यात् चेत् अधिजगे इति प्रयोगः न स्यात् गाङ्गादेशे कृते सति अनन्तरं द्वित्वे कृते अधिजगे इति प्रयोगः भवति अधिजगे इति प्रयोगः लिटि भवति अनन्तरम् अध्यजीगपत् अत्र अध्यजीगपत् लुङि अध्यजीगपत् किमस्ति अध्यगीष्ट अध्यगीष्ट अथवा अध्यागीष्ट इति अस्ति वा तद् अध्यगीष्ट इति भवति हा आडागमः सत्यम् अध्यागीष्ट अध्यागीष्ट इति अस्ति आडागमः कर्तव्यः आडागमः इङ्गः अजादित्वात् अध्यगीष्ट होना अथवा आङ् अध्यगीष्ट इत्येव अस्ति अध्यगीष्ट अध्यगीष्ट सत्यं गाङ्गादेशानन्तरं तत्र लावस्थायाम् अट् इणोगा लुगि इति अस्ति किमस्ति लुङ् लिगोः तत्र यदि एवम् उच्यते गाङ्गादेशः लावस्थायामेव भवति लावस्थायामेव गाङ्गादेशः भवति चेत् लुङि परतः गाङ्गादेशः भविष्यति पूर्वं गाङ्गादेशानन्तरं पुनः अडागमः लुङ् लङ् लृङ् ष्वनुदात्तः तत्रापि लकारादौ लुङि लकारादौ लङि लकारादौ लृङि अडागमः क्रियते लावस्थायामट् सिद्धावस्थायामट् इति पक्षद्वयं वर्तते तत्र लावस्थायामट् इति सिद्धान्तपक्षः लावस्थायामट् इति सिद्धान्तपक्षः अस्ति सिद्धावस्थायामट् इत्यपि वर्तते एकः पक्षः लेकिन किन्तु भाष्यकारैः लावस्थायामट् इत्येव सिद्धान्तः लावस्थायामट् इति सिद्धान्तः लावस्थायामेव गाङ् आदेशः गादेशः भी लावस्थायामेव भवति एवं अडागमोपि लावस्थायामेव भवति तर्हि पूर्वं गाङ् आदेशः अनन्तरम् अडागमः तत्र प्रायः गाङ् किमस्ति सूत्रं गाङ् लिटि विभाषा लुङ् लिङ्गो विभाषा लुङ् लिङ्गो तर्हि लुङि लकारादौ लुङि तत्रैव तथैव अर्थवर्णनं कर्तव्यं लकारादौ लुङि गाङ्गादेशः विभाषया भवति इति वक्तव्यम् एवं लुङ् लङ् लृङ् ष्वनुदात्तः इति अस्ति इदानीं लकारादौ लुङि अडागमः भवति इति वर्तते तर्हि अत्र पूर्वं किं स्यात् तर्हि आडागमः स्यात् खलु इदानीम् आडयादीनाम् इत्यनेन आडागमः अपि प्राप्तः एवं विभाषा लुङ् लिङ्गो लुङ् लुङो लङ् लुङ् लिङ्गोः इति सूत्रेण गाङ्गादेशः अपि प्राप्तः तर्हि अनयोः किं स्यात् परत्वं कस्य अस्ति गाङ्गादेशस्य भवति पश्यतु परत्वं कस्य अस्ति गाङ्गादेशस्य भवति परत्वात् गाङ्गादेशः भविष्यति तदनन्तरम् इदानीम् अडागमः भविष्यति परत्वात् गाङ्गादेशः नित्यत्वम् उभय अल्पापेक्षं समानं निमित्तम् उभयोः समानं निमित्तम् अयमपि लकारं दृष्ट्वा भो तद् अडागमः अपि धातोरेव भवति भवतु तेन किम् इदानीं कीदृशः निमित्तसमुदायः आडागमे अपेक्षितः कीदृशश्च समुदायः गाङ्गादेशे अपेक्षितः इ
लुङ् इति समुदायः गाङ्गादेशार्थम् अपेक्षितः। एवं अडागमार्थम् अथवा आडागमार्थं किम् अपेक्षितम्? इ लकारः इत्युक्ते लुङ् इत्येव खलु। इ ल अयमेव समुदायः अपेक्षितः। तत्र अन्तरङ्ग बहिरङ्ग भावो नास्ति किमपि, उभयोः समाननिमित्तकत्वं, नित्यत्वमपि उभयोः अस्ति। नित्यत्वेनापि वारणं न भवति। इदं पूर्वम् अडागमः क्रियतां तदनन्तरमपि गाङ्गादेशः भवितुमर्हति, पूर्वं गाङ्गादेशः क्रियतां तदनन्तरमपि भवितुमर्हति। नित्यत्वं किम्? आडागम सत्यम्, आडागमापेक्षया गाङ्गादेशस्य नित्यत्वमस्ति। अतः आडागमं प्रबाध्य गाङ्गादेशः नित्यत्वात् भविष्यति। गाङ्गादेशे कृते सति तदनन्तरं अडागमः एव भवति, तदनन्तरम् अडागमः भवति। इदम् अजादित्वं नास्ति, अत्र अजादित्वं नास्ति। अत्र अजादित्वम् आनेतुं न शक्यते। गाङ्गादेशे इकारवृत्ति परत्वमस्ति, भवतु नाम परत्वम्। इदानीं किमस्ति पश्यतु, इदानीं किमस्ति? इदानीं पश्यतु, इ ल इति स्थितिः। अस्याम् अवस्थायाम् इकारस्य स्थाने गाङ्गादेशः प्राप्तः। अस्यामेव अवस्थायाम् आडजादीनाम् इत्यनेन आडागमो भवति। तत्र गाङ्गा आडागमे कृते अकृते, आडागमे कृते अकृतेपि गाङ्गादेशः प्रसक्तः। तर्हि कृताकृतप्रसङ्गित्वं गाङ्गादेशे अस्ति, गाङ्गादेशविधायके शास्त्रे अस्ति। अतः गाङ्गादेशविधायकं शास्त्रं नित्यम्। यद्यपि आडागमविधायकं शास्त्रं परं, तथापि इदं नित्यम्। किन्तु गाङ्गादेशे कृते आडागमस्य प्रसक्तिः नास्ति। गाङ्गादेशे कृते आडागमस्य अतः तत्र नित्यत्वं, तत्र परत्वमस्ति, किन्तु परत्वापेक्षयापि नित्यत्वस्य बलवत्वमस्ति। नित्यस्य बलवत्वात् पूर्वं गाङ्गादेशः, नित्यत्वात् गाङ्गादेशः भविष्यति। गाङ्गादेशे कृते सति गा ल आर्धातुके इत्यस्य नास्ति, लुङ्गि तावदेव। लुङ्गि अस्ति चेदपि कः क्लेशः? अस्ति चेत् कः दोषः? विषयसप्तमी अस्ति। लुङ् न, आर्धातुकस्य विवक्षा है। आदेशात् प्राक्, लुगादेशात् प्रागेव, लावस्थायामेव, तत्र सर्वत्र एवमेव अस्ति। गाङ्गादेश लावस्थायां किं किं अवगतं खलु? नित्यत्वात् गाङ्गादेशः भविष्यति, अनन्तरम् अडागमः भविष्यति, आडागमः न भवति। तर्हि अध्यजीगपत् इत्यादि अध्यगीष्ट, अध्यगीष्ट इति रूपस्य सिद्धिः भवति। अतः एवं रीत्या तस्य धातुः। अस्तु, अग्रे किमस्ति उच्यताम्? अर्थवत्वादिति आरोपितार्थवत्वादित्यर्थः। कुत्र मूले किमस्ति? इकारः अर्थवान् अर्थवत्वात् कुत्र अस्ति? कुत्र मूले? कन् प्रत्ययः तत्र तद्धितः अत्यन्तस्वार्थिकः तद्धितः, तस्यापि अर्थवत्वम् अस्ति इति उक्तं। तत्र उक्तं कल्पनामात्रं तत् इति न चेत् न, नैषा शास्त्रसम्मता अर्थवत्ता इति चेत् तत्रापि तत्र द्वितीय तृतीय तुर्याण्यन्यत्रस्याम् इति सूत्रस्थं भाष्यं प्रमाणम् इत्यादिकम् उक्तम्। अर्थवत्वात्, प्रकृत्यर्थेनैव अर्थवत्वात्। किमस्ति अर्थवत्वात् इति? शास्त्रकृत भाष्यकृतादिः।
शास्त्रकृत सम्मता, नैषा शास्त्रकृत सम्मता, नैषा कल्पना शास्त्रकृत सम्मता इत्यत्र शास्त्रकृत इति पदस्य कः अर्थः? भाष्यकृत, भाष्यकार सम्मता। अग्रे सम्मतेति तद्धित विषये इति शेषः। तद्धित विषये, तद्धित विषये एषा कल्पना शास्त्रकृत सम्मता नास्ति इति चेत् तथा न, शास्त्रकृत सम्मता एव वर्तते। औत्सर्गिकं प्रवृत्तौ हेतुमाह इष्टस्थलेऽपि इति। तत्र उक्तं यदि न्यायस्य आदित्यत्वात् प्रवृत्तिः न भविष्यति इति उक्तं खलु पूर्वपक्षिणा। तर्हि उक्तं न्यायस्य आदित्यत्वेऽपि औत्सर्गिकी प्रवृत्तिस्तु भविष्यत्येव। इष्टस्थलेऽपि यदि न्यायस्य प्रवृत्ति, औत्सर्गिकी प्रवृत्ति नाम इष्टस्थले प्रवृत्ति, इष्टस्थलेऽपि यदि न्यायस्य प्रवृत्तिः न स्यात् तर्हि न्यायस्य निरर्थकत्वमेव स्यात्, निष्प्रयोजनत्वमेव स्यात्। अग्रे पञ्चम्यर्थ हेतुत्वानुवादकः। कुत्र कुत्र च विभागाच्च निर्विषयत्वापादात्, अन्यथा न्यायस्य निर्विषयत्वापादात् च इत्यस्य कोऽपि अर्थः नास्ति। अनुवादः इत्युक्ते तत्र कोऽपि अर्थविशेषः नास्ति। पञ्चम्यर्थस्यैव अनुवादः, सः अनुवादकः अस्ति इत्युक्ते तत्र अर्थविशेषः कोऽपि नास्ति। अनुवादकः, पञ्चम्यर्थः हेतुत्वं, निर्विषयत्वापादात् इत्यस्यैव समुच्चायकः न इत्यर्थः। सः समुच्चायकः कस्यचित् हेतोः समुच्चायकः चकारः नास्ति, अनुवादकः अस्ति, वाक्यालङ्कारे वर्तते तावदेव। जातम् इदं प्रकरणं समाप्यताम् इदं। बस एक प्रकरण हो गया ना। चलते हैं हमारे